इंद्राय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अधोक्षराय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्री कृष्णाय नमः पवित्रं देवी तेषां रत्नो विरक्षिव्रतं महसमुद्रं वरुणस्थिरोदो धीरा इच्छेवरुणेश्वरम् ओम प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता देवी गायत्री छन्दः समस्तविहारतीनां प्राणायामे विनियोगः तमेव राजाधिपतिर्बभूवा सङ्कीर्णनाकाशपतिरन्नराणां सुमङ्गल्यं वरदमूर्ते श्रीमन्महागणाधिपते नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः मातापितृभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः कालकामपरशुरामेभ्यो नमः शशिपुरन्दराभ्यां नमः उमामहेश्वराभ्यां नमः लक्ष्मीनारायणाभ्यां नमः एतत्कर्मप्रधानो जगदम्बात्रिगुणात्मिका महालक्ष्मी परमेश्वर्यै नमः सर्वान्तर्यामी श्रीमद्गोपालकृष्णाय नमः विघ्नमस्तु सुमुखश्चैकदन्तश्वपितौगजकर्णकालम्बोदरशविघ्ननाशोगणादिवाः धूम्रकेतुर्गणाध्यक्षो भालनरोगजाननः द्वादशैतानि यः पठे शृणुयात् विद्यारम्भे वाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये साधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते सर्वदा सर्वकार्येषु नास्तिरेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलायतनं सुबिनन्ददेव तारापदञ्चन्द्रपदन्तदेव विद्यावदन्तैव वदन्तदेव लक्ष्मीपतेङ्ग्रीगं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरषां हृदयस्थो जनार्दनः विनायकं गुरुं ब्रह्म विष्णुमहेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्वरातुरैः सर्वविघ्नादस्तस्मै गणाधिपतये नमः सर्वेश्वरार्धकार्येषु त्रयस्त्रिभुवनेश्वरः दिव्यादिशन्दनसिद्धिं ब्रह्मेशान जनार्दनः विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानः सद्यब्रह्मणो द्वितीयपरार्थे विष्णुपदे श्रीश्वेतवाराः कल्पे वैवस्वरमन्वन्तरे अष्टाविंशतितमे युगे युगचतुष्के कलियुगे कलिप्रवदने भरतवर्षे भरतखण्डे जम्बुद्वीपे दण्डकारण्ये देशे गोदावर्याः दक्षिणे तीरे शालिवानकस्मिन् वर्तमाने व्यापारनिर्माणे न क्रोधी नाम संवत्सरे दक्षिणायने वर्षे ऋतौ श्रावणमासे कृष्णपक्षे चतुर्थ्यान्तिथौ भृगुवासरे रेवती दिवसनक्षत्रे मीनसरे चन्द्रे सिंहसरे श्रीसूर्ये वृषभसरे कुम्भेशनं शेषेषु ग्रहेषु एतायतं राशिस्थानसरेषु सत्सु शुभयोगे शुभकर्णे एवं गुणविशेषेण विशिष्टायां शुभपुण्डलितो मम आत्मना श्रीपरमेश्वरप्रीत्यर्थं गुरुप्रसादशर्मणायजमानेन संकल्पितं देवी भागवत नवः पारायणकर्मण्याचार्येन कृतः काश्यपपुत्रोत्पन्नः महेशशर्मा जगदम्बा महालक्ष्मी परमेश्वरी प्रीत्यर्थमद्यो षष्ठेन्नी सप्तमेन्नी सप्तमदिनप्रयुक्ताध्यायपठनाख्यं कर्म करिष्ये तत्रादविघ्नतमः गणपतिस्मरणं सद्गुरुपादुकास्मरणं शरीरतीर्थं न्यासान् कलशाद्यर्चनं च करिष्ये सरस्वतीपूर्णं करिष्ये गणानन्दाशोगणपतिस्मरणे विनियोगः ॐ गणानान्त्वा गणपतिं भामहे कविं कवीनामोपमश्रवत्समं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानश्रवन्मधुभिः नमः ॐ भूर्भुवस्वामः कामधेनुर्विघ्नं गुरु नमो गुरुभ्यो गुरुपादुकाभ्यो नमो परिपादकाभ्यः आचार्यदेवपादकाभ्यो नमो लक्ष्मीपरिपादकाभ्यः श्रीगुरुपरमगुरुपरमेश्वरगुरुसद्गुरुपादकाभ्यो नमो नमः ॐ दुर्गे स्मृता हरसभीतिमशेषणतो सस्यै स्मृता मतिमतीव शुभान् ददाति दारिद्र्यदुःखभयहारणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वक्लेशापहर्त्री श्रीमद्दुर्गायै नमः पृथ्वीदिमन्त्रस्य मेरुवृषऋषिः गुरुमो देवतासुतनन्दासयोगः ॐ पृथ्वीत्यादृतादोगा देवितो विष्णुनादृता ॐ ऊर्ध्वकेशे दक्षिणे देविषकाबन्धे कमण्डे यवराडधे ॐ अवसर्वन्ति देवभूतानि ये भूतं जगद्राजगद्राज्ञापक्रामन्दभूतानि विशाचा सर्वं सर्वेषां विरोधेन जपकर्मसमारभे नन्दातुमर्दे समुद्रवसने देवीमण्डले नमस्तुभ्यं देवाः यतनापयन्तु विष्णुदेवेन रक्षद्वैतभूमौ कादेशं कुर्याद येभ्यो दिवामितृत्यस्य वामदेव बृहस्पतिर्विष्णुदिवासृषभ मनुष्यगन्धनिवारणे विनियोगः ॐ येभ्यो मातानो मदभिनवदेभ्यः उक्तरत्मानरपरान्ददामादिदानुरासस्ये ॐ एवाभिजयविष्णुदेवाय ऋण्ययज्ञैर्वेदं नमः विदवेदं
नमः कलिमा लक्ष्मी सरस्वत्यो देवताः नन्दा शाकम्भरी भीमा शक्तयः रक्तदन्तिका दुर्गा ब्राह्मणजोपजानि अग्निमासुर्या सद्वानि जगदम्बा महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका सच्चिदानन्दस्वरूपिणी महालक्ष्मी परमेश्वरी इत्यर्थे न्यासे जपे च विनियोगः ओम अयम् अंगुठाभ्यान्मा ओम ह्रीं दृढनिभ्यान्मां क्लीं मध्यमाभ्यान्मां चामुण्डाय नामिकाभ्यान्मा विच्चे कनिष्ठिकाभ्यान्मा ह्रीं क्लीं चामुण्डाय विच्चे करतलकरवृटाभ्यान्मा ऐं ह्रदयन्मा ह्रीं दृढिकां क्लीं निकाभ्यां चामुण्डाय कवचं विच्चे नितद्रविडो ऐं ह्रीं क्लीं चामुण्डाय विच्चतराजपटे दिग्बन्धः याकुण्ड कलशादिदेवताभ्यो नमः नमस्करोमि पवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवाह स्मरेत् पुण्डरीकाक्षं स्वभायाभ्यन्तरशुचिः पुण्डरीकाक्षाय नमः तद्ध्यानं अक्षस्रक्परशुकदे शुकुदेशं बन्धनं पुण्डिकान् दण्डं शक्तिमसञ्चरमचरणं घण्टासुराभाजनं शूलं पाशसुदर्शने च धीमस्ते प्रभातप्रभा महालक्ष्मी सर्वोजस्थिता श्री नारायण करवीर नमस्ते सुमहामये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते या कुन्देन्दुतुषारहारधवदाया शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माचलशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती श्रीराड्यावः महालक्ष्मी परमेश्वर्यै नमः पुस्तकाधिष्ठात्रे सरस्वत्यै नमः ध्यायामि ओं पूर्वस्वा जगदम्बा महालक्ष्मी परमेश्वर्यै नमः पुस्तकाधिष्ठात्रे सरस्वत्यै नमः विलेपनार्थे चन्दनं समर्पयामि हरिद्राङ्कुङ्कुमं च समर्पयामि जगदम्बा महालक्ष्मी परमेश्वरी सप्तशती पुस्तकाधिष्ठात्रे सरस्वत्यै नमः यथा लाभपुष्पं तुलसीपत्रं च समर्पयामि जगदम्बा महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वत्यै नमः धूपदीपौ समर्पयामि जगदम्बा महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वत्यै नमः नैवेद्यार्थे खाद्य नैवेद्यं समर्पयामि ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं यनाय स्वाहा उदानाय स्वाहा सोमणे स्वाहा नैवेद्यं समर्पयामि उत्तरापूर्तमस्तप्रक्षालं मुखप्रक्षालं समर्पयामि ताम्बूलफलदक्षिणा समर्पयामि फलार्थे रम्भापदं च समर्पयामि नमस्करोमि जगदम्बा महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वत्यै नमः इति मार्दिते प्रदक्षिणां परिकल्पयामि नमस्कारं समर्पयामि ओं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामोवित्र्यवधू महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वती नमः मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि या देवी स्वेदेर्वेदपारगैः सा मे वसति जुभाग्रिमा कुत्रुगाख्या सरस्वती मत्समः पातकी नास्ति पापग्नि तत्समानिः एवं ज्ञात्वा महादेवी योग्यं ददा गुरु जगदम्बा महालक्ष्मी परमेश्वरी पुस्तकाधिष्ठात्रे सरस्वती नमः प्रार्थनां समर्पयामि अनेन कृतपूर्णतेन श्रीजगदम्बा महालक्ष्मी परमेश्वरी प्रीयतान्नं नमो तत्सत् ब्रह्मार्पणमस्तु जय जगदम्ब उदयोस्तु सरस्वत्यादिरूपे चित्सदानन्दमये चण्डिके त्वां ब्रह्मविद्याप्राप्त्यर्थं वयं सर्वदा ध्यायामः ॐ सिद्धे ध्यायावः जय जगदम्ब उदयोस्तु श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषराड्याः मूकं करोति वाचालं यत्कृपातमहं वन्दे परमानन्दमाधवं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं स जयति सिन्दूरवदनो देवो यत्पादमङ्गलस्मरणं वासरमणिरिव तमसां राशयन्नाशयति विघ्नानां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् दृष्ट्वा वाकिलं जगदं सत्स्वरूपं शक्त्या त्वया त्रिगुणया परिपाति विश्वं संवृत्य कल्पसमये रमते तथैका तां सर्वविश्वजननीं मनसा स्मरामि जय जगदम्बोदयोस्तु ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे श्रीनारायण उवाच अदत्तात् सविदुः प्रोक्तमयुतं राहुमण्डलं नक्षत्रवच्चरति च संहिकेयो तदर्णा सूर्यचन्द्रमसौरेवमर्दन संविकासुतः अमरत्वं च खेटत्वं यो विष्णुनुग्रहात् यदस्तरणैर्बिम्बं तपतो योजनायुतं तच्छादको सुरोज्ञेयोऽप्यर्कसहस्रविस्तरम् त्रयोदशसहस्रं तु सोमस्याच्छादको ग्रहः यः पर्वसमये वैरानुबन्धी छादको भवत
ततो सूर्याचन्द्रमसोर्दूराद् भवेच्छादनकारकः तन्निशम्यो भयत्रापि विष्णुना प्रेरितं सुखम् चक्रम सुदर्शनं नाम ज्वालामालातिभीषणं तत्तेजसा दुस्सहेन समन्तात् परिवारिताम् मुहूर्तो द्विजमानस्तु दूराच्चकितमानसः आरान्निवर्तते सोऽयम् उपराग इति वः उच्यते लोकमध्ये तु देवर्षे अवबुध्यतां ततोधस्तात् तमा समाख्याता लोकाः परमपावनाः सिद्धानां चारणानां च विद्याध्राणां च सत्तमो योजनायुतविख्याता लोकाः पुण्यनिषेविताः ततोऽप्यधस्तात् देवर्षे यक्षाणां च सरक्षसां पिशाचप्रेतभूतानां विहाराजिरमुत्तमम् अन्तरिक्षं च तत्प्रोक्तं यावद्वायुः प्रभातिः यावन्मेघास्ततोद्यन्ते तत्प्रोक्तज्ञनको विदयैः ततोधस्ताद्योजनानां शतं यावद्विजोत्तमं पृथिवी परिसङ्ख्याता सुवर्णस्येन सारसा हंसादयः प्रोत्पतन्ति पार्थिवाः पृथिवी भवाः भूसन्निवेशावस्थानं यथावदुपवर्णितम् अधस्तादवने सप्तो देवर्षे विवरा स्मृताः एकैकशो योजनानां मायामोच्छ्रायतः पुनः अयुतान्तरविख्याताः सर्वर्तु सुखदायकाः अतलं प्रथमं प्रोक्तं द्वितीयं वितलं तथा तृतीयं सुतलं प्रोक्तं चतुर्थं वैतलातलं महातलं पञ्चमं च षष्ठं प्रोक्तं रसातलं सप्तमं विप्रवातालं सप्तैते विवराः स्मृताः एतेषु बिलस्वर्गेषु दिवोऽप्यधिकमेव च कामभोगैश्वर्यसुखसमृद्धभुवनेषु च नित्योद्यानविहारेषु सुखास्वादः प्रवर्तते दैत्याशकाद्रव्याश्च दानवाबलशालिनः नित्यप्रमुदिता रक्ताः कलत्रापत्यबन्धुभिः सुहृद्भिरणजीवाद्य संयुताश्वराः ईश्वरादप्रतिहत कामा माया विनश्यते निवसन्ति तदाहृष्टः सर्वार्थ सुखसंयुताः मयेन मायाविहुना येषु च निर्मिताः निर्मिता पुरः प्रकाशमाशो प्रकाशमयो भक्तामणिप्रवरशालिनः विचित्रभवनाट्टालगोपुराद्या सहस्रजः सभाचत्वर चैत्यादि शोभाढ्याः सुरदुर्लभाः नागासुराणां मिथुनैः सपारावर्तसारकैः कीर्णकृतिर्भूमिश्च विवरेश गृहोत्तमैः अलङ्कृताश्चका सन्ति उद्यानानि महान्ति च पुनः प्रसन्नकारीणि फलपुष्पविशालिभिः ललनानां विलासार्हस्थानैः शोभितभाञ्जि च नानाविहङ्गमौरात संयुक्तजलशाराशिभिः स्वच्छारणपूरितहृदये पाठिनसमलङ्कृतैः जलजन्तुक्षुब्धनीरजातैरनेकशः कुमुदोत्पलकल्हार नीलरक्तोत्पलैस्तथा तेषु कृतनिकेतानां विहारैः सङ्कुलानि च इन्द्रियोत्सवकारैश्च तथैव विविधैश्वरैः अमराणां च परमां श्रियं चातिशयन्ति च यत्र नैव भयं क्वापि कालाङ्गैर्दिनरात्रिभिः यत्र हि प्रवराणां च शिरसैर्मणिमरश्मिभिः नित्यन्तमप्रबाध्येत सदा प्रस्फुटकान्तिभिः न वा एतेषु वसदां दिव्यौषधिरसानय्यनैः रसान्नपानस्नानाद्यैर्नाधयो न च वा व्याधयः वलीफलितजीर्णत्ववैवर्ण्यस्वेदगन्धताः अनुत्साहववोवस्था न बाधन्ते कदाचन कल्याणानां सदा तेषां न च मृत्युभयं कुतः भगवत्तेजसोऽन्यत्र चक्राच्चैव सुदर्शनात् यस्मिन् प्रविष्टे दैतेय वधूनाङ्गरपराशयः प्रायो भयात् पतन्त्येव स्रवन्ति ब्रह्मपुत्र श्रीमद्देवी भागवते अष्टमस्कन्धे राहुमण्डलादिव स्थानवर्णनम् अष्टादशः जय जय जगदम्बोदयो ओम ऐं ह्रीं क्लीं डं डै विचे श्रीनारायण वाच प्रथमे तदाख्यमनोर्मय्यमपुत्रो बलो मयपुत्रो वर्तते खर्ववर्गकृत नारायण षण्णवद्यो येन दृढा माया सर्वार्थसाधिकाः मायाविनो याश्च सद्यो धारयन्ति च काश्चन जृम्भमाणस्य यस्यैव बलस्य बलशालिनः स्त्रीगणा उपपद्यन्ते त्रयलोकविमोहनाः पुनः पुंशल्यश्चैव सवैरिण्यकामिन्यश्चेति विजृताः या वै विलायनं प्रेष्टं प्रविष्टं पुरुषं रहः रसेन हटकाख्येन साधयित्वा प्रयत्नदा स्वविलासावलोकानुरागस्मितविगूहनैः संलापविभ्रमाद्यैश्च रमयन्त्यापि तस्ताः स्त्रियः यस्मिन्नुपयुक्ते जनो मनुते बहुधा स्वयम् ईश्वरोऽहमसिद्धो नागायुतबलो महान् आत्मनं मन्यमानः सन्मदान्ध इव कथ्यते एवं प्रोक्ता सदिश्चात्र अतलस्य च नारद द्वितीयविवरस्यास्त्र विवस्यात्र वितलसेवोदत भूतलाधस्तले चैव वितले भगवान् भुवा हटकेश्वर नामायं स्वपार्षदगणैर्वृतः प्रजापतिकृतस्यापि सर्गस्य ब्रह्मणाय च भवान्या मिथुनी भूय आस्ते देवाधिपूजितः भवयोर्वीर्यसम्भूता हटकेश्वरिदुत्तमा समिद्धो मरुतावन्निरोजसा पिबति वहि तन्निष्ठ्यूतं हाटकाख्यं सुवर्णं दैत्यवल्लभं दैत्याङ्गनां भूषणार्हं सदा तन्धारयन्ति तद्वेलाधस्थलात् प्रोक्तं सुतनाख्यं बिलेश्वरं पुण्यश्लोको बलिर्नाम आस्ते वैरोच निर्मुने महेन्द्रश्रितदेवस्य शीर्षु प्रियमुत्तमं त्रिविक्रमो भगवान् सुतले बलिमानयत त्रैलोक्यलक्ष्मी मालिप्य स्थापितः किल दैत्यराट इन्द्रादेशवाप्यलब्धाया सा श्रीस्तमनुवर्तते तमेव देवदेवेश मारादेति भक्तितः व्यपेतसाध्वसोऽद्यापि वर्तते सुतलाधिपः भूमिदानफलं ये तत्पात्रभूतेऽखिलेश्वरे वर्णयन्ति महात्मनो नैतद्युक्तिं च नारद वासुदेवे भगवती पुरुषार्थप्रदे हरो एतद्दानफलं विप्रो सर्वथा न हि युज्यते
यस्यैव देवदेवस्य नामानि विवशो गृणन् स्वकीयकर्मबन्धीय गुणान् विधुनुतेञ्जसा यत्क्लेशबन्धहानाय साङ्ख्ययोगादिसाधनं कुर्वते यतनो यत्नं भगवत्यखिलेश्वरे न चायं भगवान् अस्माननु जग्राह नारद मायामयं च भोगानाम् ऐश्वर्यं व्यतनोत्परा सर्वक्लेशादिहेतुं ददात्मानुस्मृतिमोषणं यं साक्षात् भगवान् विष्णुः सर्वोपायविधीश्वरः याञ्छाच्छलेनापहृतं सर्वस्वं देहशेषगम् अप्राप्तान्योपाय ईशः पाशैर्वरुणसम्भवैः वारुणसम्भवै वन्दयित्वा वमुच्चापि गिरिधर्यामि वा ब्रवीतो असाविन्द्रो महामूढो यस्य मन्त्रे बृहस्पतिः प्रसन्नमिमत्यर्थो बन्धयित्वा ममुच्चापि गिरिधर्यामि वा ब्रवीत असाविन्द्रो महामूढो यस्य मन्त्री बृहस्पतिः प्रसन्नमिमत्यर्थ मया च लोकसम्पदं त्रैलोक्यमिदमैश्वर्यं कियदेवाति तुच्छतां आशिजां प्रभवं मुक्ता यो मूढो लोकसम्पदि अस्मत्पितामहः श्रीमान् प्रह्लादो भगवत्प्रियः भगवद्दास्यं वव्रे विभोत्सस्य सर्वलोकोपकारकः पितृमैश्वर्यमतुलं दीयमानं च विष्णुना नैवै भगवत्प्रियः दस्यातुलानुभावस्य सर्वलोकोपदीपतः अस्मद्विधो नाल्पपक्वेतरदोषोऽवगच्छति एवैन्दत्यवधिस्सोऽयं बलेः परमपूजितः सुतले वर्तते यस्य द्वारपालो हरिद्वयम् एकदा दिग्विजये राजा रावणो लोकरावणः प्रवेशन् सुतले येन भक्तानुग्रहकारिणा पादाङ्गुष्ठेन प्रक्षिप्तो योजनायुतमत्र हि एवं भूतानुभावोऽयं बलिः सर्वसुखैकवृतो आस्ते सुतलराजस्थो देवदेव प्रसादतः श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रं संहितायाम् अष्टमस्कन्धे अतल वितल सुतल लोकवर्णनम् एकविंशः जय जगदम् एकोनविंशः जय जगदम्ब ओम ऐं ह्रीं क्लीं चामुण्डाय श्रीनारायणवाच ततोधस्ताद्विवरकं तलातलमुदीरतं दानवेन्द्रो मयो नाम त्रिपुराधिपतिर्महानो लोक्याशङ्करेणायं बाधितो दग्ध तालितो दग्धभूश्रयः देवदेव प्रसादात् तु लब्धराज्यसुखां आचार्यो मायिनां सोऽयं नानामायाविशारदा पूज्यते राक्षसैर्घोरैः सर्वकार्यसमृद्धये ततोधस्तात् विख्यातं महातलमिति स्फुटं सर्पाणां काद्रवेयाणां गणक्रोधवशो महा अनेकशतां विप्रप्रधानान् कीर्तयामि ते कुहकस्तक्षकश्चैव सुषेण कालीयस्तथा महाभोगा महासत्त्वा क्रूरा क्रूरस्वजातयः पतत्रिराजाधिपतेरुद्विग्नाः सर्वैव ते स्वकलत्रापत्य सुहृत्कुटुम्बस्य च सङ्गताः प्रमत्ता विहरन्त्येव नानाक्रीडाविशारदाः ततोधस्ताच्च विपरे रसातलसमाउभये दैतेयानि वसन्त्येव पणयो दानवाशये निवातकवचानां हिरण्यपुरवासिनः कालया इति च प्रोक्ताः प्रत्यनिकाः विरभुजाम् महोजसश्चोत्पत्त्यैव महासाहनिसनस्तदा सकलेशस्य च हरे तेजसा हतविक्रमः विलेशया इव सदा विवरे निवसन्ति ये वै वाग्भेः सरमया शक्रदूत्या निरन्तरम् मन्त्रवर्णाभिरसुतास्ताडिता बिभ्यसि स्म ततोऽप्यधस्तात् पाताले नागलोकाधिपालकाः वासुकी प्रमुखाः शङ्खो पुलिकश्वेत एव च धनञ्जयो महाशङ्खो धृतराष्ट्रः सदैव च शङ्खचोडकम्बलाश्वतरो देवो पदत्तकः महामर्जा महाभोगा निवसन्ति विशोल्बणाः पञ्चमस्तकवन्तश्च फणा सप्तकभूभूषिताः केचित् दशफणाः केचित् शतशीर्षास्तथा परे सहस्रजलधके रोजिष्णुमणिधारकाः पातालरन्ध्रतिमिरनिकरं स्वमरीचिभिः वेधमन्ति च देवर्षे सदा सञ्जातमन्यवः अस्य मूलप्रदेशे त्रिंशत्सहस्रकेन्तरे योजने परिसङ्ख्याते तामसे भगवत्कला अनन्ताख्या समास्ते सर्वदेव प्रपूजिता अहमेत्यभिमानस्य लक्षणं यं प्रजक्षते सङ्कर्षणं सात्वतीयाः कर्षणं द्रष्टृदृश्ययो इदं भूमण्डलं यस्य सहस्रशिरसप्रभोः अनन्तमूर्ते शेषस्य ध्रियमाणं च शीर्षके पृथ्वीगोलमशेषं हि सिद्धार्थ इव लक्ष्यते यस्य कालेन देवस्य सञ्जिहीर्षोः समं विभो चराचरं प्रभोरन्तरविवरादुतपद्यतो साङ्कर्षणो नाम रुद्रो व्यूहैकादशशोभितः त्रिलोचनश्च त्रिशिखं शूलमुत्तम्भयन् स्वयम् उदतिष्ठन्महासत्त्वो महाभूतक्षयङ्करः यस्याङ्घ्रिकमलद्वन्द्वशोणाञ्जनकमण्डले विराजनमणिबिम्बेषु महाहिपतयो निशाम् एकान्तभक्तियोगिनः सहसात्वदपुङ्गवैः प्रणमन्तः स्वमूर्ध्नाते स्वमुखानि समीक्षते सुरत्कुण्डलमाणिक्यप्रभामण्डलभाञ्जपि सुखपोलानिचारुणि गण्डस्थलद्युमन्तिज नागराजकुमार्योऽपि चारवङ्गवेदशत्वेषा विशदैर्विपुलैस्तद्वद् धवलैः
सुभगैस्तथा रुचिरैर्पुण्यदण्डैः च शोभमाना इतस्ततः चन्दना गुरुकाश्मीरपङ्कलेपेन भूषिता तदभिमर्षसञ्जातकामावेशसमाहिताः ललितस्मितसंयुक्ताः सव्रीडं लोकयन्ति च अनुरागमदोन्मत्तविघूर्णारुणलोचनं करुणावलोकनेत्रं च आशासानास्तथा शिजाः सोऽनन्तो भगवान् देवो अनन्तसत्तवो महाशयः अनन्तगुणवारधिश्च अधिदेव महाद्युतिः संवृतामर्षरोषादिवेगो लोकशुभाय च आस्ते महासत्त्वनिधिः सर्वदेव प्रपूजितः ध्यमनस्वरसिद्धैस्सुरयैश्चोरगैस्तथा विद्याधरैश्च गन्धर्वैर्मुनिसङ्गैश्च नित्यशः अनारतमदोन्मत्तो लोकविह्वललोचनः वाक्यामृतेन विबुधान् स्वरपा स्वपार्षदगणानपि आप्यायमानः स विभुर्वैजयन्तीं सृजन् ददत अम्लानाभिनवैः स्वच्छैस्तुलसीदलसञ्चयैः महाद्यन्मधुकरव्रातघोषश्रीसंयुतां सदा नीलवाजा देवदेव एककुण्डलभूषितः हलस्य ककोदेन्यस्तसूपीवरभुजो व्ययः महेन्द्रकाञ्चतिं यद्वद्वरत्राञ्च पतङ्गवान् उदारलीलो वर्णितः सात्वतर्षभैः देवी भागवते महापुराणे अष्टादशदादर्यां नाम विंशोऽध्याय जय जगदम्ब उदयोस्तु वै मृं जम्डैविच श्रीनारदवाच तस्यानुभावं भगवान् ब्रह्मपुत्रसनातना सभायां ब्रह्मदेवस्य गायमानो उपासते उत्पत्तिस्थितिलय हेतवोऽस्य कल्पाः सत्वाद्या प्रवृतिगुणाय दीक्षया सन्न यद्रूपं ध्रुवमकृतं यदेकमात्मन् नानादात् कथमो देवे तदसत्वर्म मूर्तेन्नः परकृपया बभारसत्वं संशुद्धं सदसदिदं विभाति यत्र यल्लीलां मृगवतिराददेन वद्या मादादों सजनमनामुस्युदारवीर्यः यन्नामश्रुतमनुकीर्तयदेकमस्मादातो दारतो वा यदि पतितः प्रलम्बनाद्वा हन्त्यं ह सपति तृणामशेषमन्यं कं शेषात् भगवत आश्रयेन्मुमुक्षुः मूर्धन्यर्पितमणुवत्सहस्रमूर्धो भूगोलं सगिरेत्सरित्समुद्रसत्त्वम् आनन्त्यादनमितविक्रमस्य भूम्नः को वीर्याण्यधिगणयेत् सहस्रजिह्वः एवं प्रभावो भगवानन्दो दुरन्दवीर्यो रघुणानुभावः मूले रसायासित आत्मनन्द्रो यो लीलया क्ष्मां सुतये बिभर्ति एताह्येवेह तु नृभिर्गतयो मुनिसत्तम गन्तव्याभूषो यद्वद्यथा कर्म विनिर्मिता यथोपदेशं च कामान् सदा कामयमानकैः एतावतीर्हि राजेन्द्र मनुष्यमृगपक्षिषु विपाकगतयः प्रोक्ता धर्मस्य वशगास्तथा उच्चावचा विसदृशा यथा प्रश्नं निबोधतो नारद उवाच वैचित्रमेतल्लोकस्य कथं भगवता हृदं समानत्वे कर्मणाञ्च तन्नो ब्रूहि यथा तथाम् नारायण उवाच कर्तुश्रद्धावशादेव गतयोऽपि पृथग्विधाः त्रिगुणत्वात् सदातः साम्फलं विसदृशं दिवः नारायण सात्विक्यारा श्रद्धया कर्तु सुखिद्वं जायते सदा दुःखित्वं च तथा कर्तु राजस्या श्रद्धया भवेत् दुःखित्वं चैव मूढत्वं तामस्या श्रद्धयोदितं तारतम्यात् तु श्रद्धानां फलवैचित्र्यमीरितम् अनाद्यविद्याविहितकर्मणां परिणामजाः सहस्रज प्रवृद्धास्तु गतयो द्विजपुङ्गवो तद्भेदान् वर्णयिष्यामि प्राचुर्येण द्विजोत्तम त्रिजगत्या अन्तराले दक्षिणस्यान्दिशि हवै नारायणो भूमेरधस्तादुपरि त्वलस्य च नारद त्वतलस्य च नारद अग्निश्वाद्दा पितृगुणा वर्तन्ते पितरश्च वसन्ति यस्यां स्वीयानां गोत्राणां परमाशिषा सत्याः समाधिना शीघ्रं त्वाशासानाः परेण वै पितृराजोऽपि भगवान् सम्परेतेषु जन्तुषु विषयं प्रापितेष्वेषु स्वकीयै पुरुषैरिह सगणो भगवत्प्रोक्ता ज्ञापरो दमधारकः यथा कर्म यथा दोषं विदधाति विचारदृको स्वान् गणान् धर्मतत्त्वज्ञान् सर्वान्नाज्ञाप्रवर्तकान् सदा प्रेरयति प्राज्ञो यथा देशनियोजिता नरकानेकविंशत्या संख्यया वर्णयन्ति अष्टाविंशमितान् केचित्तानु ताननुक्रमतो ब्रे तामिश्र अन्धतामिश्रो रौरवोऽपि तृतीयकः महारौरवनामा च कुम्भीपाको परो मदः कालसूत्रं तथा चास्य पत्रारण्यमुदाहृतं सूकरस्य मुखं चान्दकूपोऽथ कृमिभोजनः सौन्दौषस्तप्तमूर्तिश्च वज्रकण्ठ एव च वज्रकण्टक एव च शाल्मली चातुते वर्षे नाम्ना वैतरणी तथा भूयोधः प्राणरोधश्च तथा विशसनं मतं लालाभक्षसारमेयादनु सारमेयादमुक्तमत सारमेयादनमुक्तमतः परम् अवीजैरप्ययः पानं क्षारकर्दम एव च रक्षोगणाङ्घ्रिसम्भोजशूलप्रोतोऽप्यतः परम् गन्धशुको वटारोधः पर्यावर्तनकः परम् सूचीमुखमिति प्रोक्ता अष्टाविंशतिनारकाः इत्येते नारका नाम यातना भूमयः पराः कर्मभिश्चापि भूतानां गम्या पद्मजसम्भवः श्रीमद्देवी भागवते महापुराणे अष्टादशसंहितायामष्टमस्कन्धे नरकस्वरूपवर्णनम् एकविंशोऽध्यायः जय जगदम्ब उदयोस्तु ॐ ऐं ह्रीं क्लीं जम्डैविचे
नारद उवाच कर्मवेदा कतवेदाः सनातनं मुने मम श्रोतव्याः सर्वथैवैते यातना प्राप्तिभूमयः श्रीनारायण उवाच यो वै परस्य वित्तानि दारापत्यानि चैव हि हरते स हि दुष्टात्मा यमानुचरगोचरः कालपाशेन सम्बद्धो यां मैरति भयानकैः तामिस्रनाम नरके पात्यते यातनास्पदे ताडनं दण्डनं चैव सन्तर्जनमतः परं याम्याः कुर्वन्ति पाषाढ्या कश्मलं याति चैव हि मूर्च्छामायाति विवशो नारके पद्मभूसुतो यः पदिं वञ्चयित्वा तु दारादीनुपभुज्यते अन्धतामिस्रनरके पात्यते यमकिङ्करैः पाद्यमानो यत्र जन्तुर्वेदना परवान् भवेत् नष्टदृष्टिर्नष्टमतिर्भवत्येवा विलम्बतः वनस्पतिर्भज्यमानो मूलो यद्वद् भवेद्यो तस्मादभ्यन्दतामिस्रो नाम्ना प्रोक्तः पुरातनैः एतन्ममाहमिति यो भूतते द्रोहेण केवलः उष्णादिप्रत्यं स्वीयं कुटुम्बं कार्यलम्बडः एतद्विहाय चात्रैव स्वाशुभेन पतेदिहो रौरवे नाम नरके सर्वसत्त्वभयावहे इह लोके मुना ये तु हिंसिता जन्तवः पुरा त एव रुरवो भूत्वा परत्र पीडयन्ति तं तस्माद्रौरवमित्याहुः पुराणज्ञामनीषिणः रुहुः सर्पादतिक्रूरो जन्तुरुक्तः पुरातनैः एवं महारौरवाख्यो नरको यत्र पूरुरः यातनां प्राप्यमाणो हि यः परं देहसम्भवः क्रव्यादानामरुरवस्तं क्रव्ये घातयन्ति च य उग्रपुरुषक्रूरः पशुपक्षिगणानपि उपरन्दयते मूढो याम्यास्तमरन्दयन्ति च कुम्भीपाके तप्ततैले उपर्यपि च नारद यावन्ति पशुरोमाणि तावद्वर्षसहस्रका पितृविप्रब्राह्मणदृक्कालसूत्रे च सान्नारके अग्न्यर्घाभ्यां दप्यमाने नारके विनिवेशितः हृत्पिपासा दह्यमानोऽन्तः शरीरस्तथा बहिः आस्ते शेते चेष्टते चावतिष्ठति च धावति निजवेदपदाद्यौ वै पाखण्डं चोपयाति च अनापद्यविदेवर्षेतं पापं पुरुषं भटाः असिपत्रवनन्नाम नरकं वेशयन्ति च कषया प्रहरन्तेव नारके तद्गतस्तदा इतस्ततो धावमान उत्तालमतिवेगतः असिपतरे छिद्यमान उभयत्र च धारभिः सञ्छिद्यमान सर्वाङ्गो हतोऽस्मीति मूर्छितः वेदनां परमां प्राप्तः पतत्येव पदे पदे धर्मानुगतं भुङ्क्ते पाखण्डफलमल्पदीः यो राजा राजपुरुषो दण्डयेद्वैद्वधर्मतः द्विजे शरीरदण्डं च पापय्यान्नरके च सः नरकेषु करमुखे पात्यते यमकिङ्करैः निष्पिटा वयवयो वयवको बलवद्भिस्तथेक्षुवद आर्धस्वरेण स्वनयन्मूर्छितः कश्मलङ्गदः सपीड्यमानो बहुधा वेदनां यात्यतीव हि विविक्तपरपीडो योऽप्यविविक्तपरव्यथाम् ईश्वराङ्गितवृत्तीनां व्यथामाचरते स्वयं सा चान्दकूपे पतति तद्विद्रोहयन्त्रिते तत्रासौ जन्तुभिः कुरूरैः पशुभिर्मृगपक्षिभिः सरीसृपैश्च मशकैर्यूकामत्कुणजातिभिः मक्षकाभिश्च दमति दन्तशूकैश्च पीड्यते परिक्रामति जयपात्र कुशरीरे च दन्तुवत् जन्तुवत् यस्तु संविहितैः पञ्चयज्ञैः काकश्च संयुतः अश्नाति चासंविभज्य यत्किञ्चिदुपपद्यते स्वपापपुरुषक्रूरैर्याम्यैश्च कृमिभोजने नरकाधमगमे दुष्टकर्मणा परिपात्यते रक्षयोजनविस्तीर्णे कृमिकुण्डे भयङ्करे कृमिरूपं समासाद्य भक्ष्यमाणश्च तैः स्वयम् अप्रत्ताप्रहुतादो यः पादमाप्नोति तत्र वै यस्तुस्तेन च बलाद्धिरण्यं रत्नमेव च ब्राह्मणस्यापहरति अन्यस्यापि च कस्यचित् अनापदि च देवर्षे तममुत्र यमानुगाः अयस्मयैरग्निपिण्डैः सदृशैर्निष्कुशन्ति च योगम्या योजितं गच्छेत गम्यं पुरुषं च या तवा तावमुत्रापि कषया ताडयन्तो यमानुगाः तिग्मया लोहमय्या च सूर्म्याप्या लिङ्गयन्ति तम् ताञ्चापि योषितं सूर्म्या लिङ्गयन्ति यमानुगाः यस्तु सर्वाभिगमनः पुरुषः पापसञ्चयी निरये मुत्रतञ्याम्याः शाल्मलीं रोपयन्ति तं वज्रकण्टकसंयुक्तां शाल्मलीं तामयस्मयीं राजन्या राजपुरुषा ये पापाखण्डवर्धिनः धर्मसेतुं विविन्दन्ति ते परेत्यगता नराः वैतरण्यां वदन्तेव भिन्नमर्यादपादकाः नद्यां निरयदुर्गस्य परिखायाञ्च नारदो यादोगणैः समन्तान्तो वक्षमाणा इतस्रः नात्मना विजयन्तेव नासुभिश्चापि नारदो स्वीयेन कर्मपाकेनोपतन्ति च सर्वतः उपपन्ति स्वीयेन कर्मपाकेनोपतपन्ति च सर्वतः विण्मूत्रपूयरक्तैश्च केशास्थिनखमांसकैः वेदो वसा संयुतानां नद्यामुपपतन्ति ते वृषलीपतयो ये च नष्टचौचागतत्रपाः आचारनियमैस्त्यक्ताः पशुचर्यापरायणाः तेऽत्रानुकष्टगतयो विण्मूत्रश्लेष्मरक्तगैः श्लेष्ममलतमापूर्णे निपतन्ति दुराग्रहाः तदेव घातयन्ति धान्यमाद्य
श्वानाग्नचरवरकर्का ये श्वानगर्दबाधीनां पतयो वै द्विजातयः मृगयारसिकातिनित्यमतीर्थे मृगघातकाः नारायण परे तां तान्यपमटा लक्ष्मीभूतान् नराधमान् इक्षुभिश्च विभिन्दन्ति तांस्तान् दुर्नयमागता ये दम्बादम्ब यज्ञेषु पशून् घ्नन्ति नराधमाः तानमुष्म्यन्यमभटा नरके वैशसे तदा निपात्ये पीडयन्ते वो कषाघातैर्दुरासरैः यो भार्याञ्च सवर्णां वै द्विजो मदनमोहितः रेतः पातयते मूढो मूत्रतं यमकिङ्कराः रेतः कुण्डे पातयन्ते रेतः सम्पाययन्ति च नारायण ये तस्य गोविन्दाश्चैव गरदाः सार्थघातकाः ग्रामान् सार्थान् विलुम्बन्ति राजानो राजपूरुषाः तान् परेतान्यमभटा नयन्ति श्वानकादनं विंशत्यधिकसङ्ख्याताः सारमेयामहाद्भुताः सप्तशत्या समाख्याता सरसवं खादयन्ति ते सारमेयादनन्नामो नरकन्दारणं मुने अतः परं प्रवक्ष्यामि अवीच प्रमुखान् मुने श्रीमद्देवी भागवते संहितायां विषमन्दे नरकप्रतापवर्णनं मद्वाविंशः जय जगदम्ब उदयोस्तु ओम ऐं ह्रीं क्लीं जम्डै विच्चे श्रीनारायणवाच ये नराः सर्वदा साक्षयन्तृतं भाषयन्ति च दाने विनिमये अर्थस्य देवर्षे पापबुद्धया नारायण ते प्रेद्यामुद्र नरके अभिचाख्येतिदारुणे योजनानां शतोच्चायात् गिरिमूर्ध पतन्ति नागाशेधशिरसस्तदवीप्रीति नामके यत्र स्थलं दृष्टदेश जलवद्वीच संयुतम् अवीजमत्तस्तत्र मत्तस्तत्र तिलशच्छिन्नविग्रहः प्रीयते जैव दैवर्षे पुनरेवावरोप्यते यो वा द्विजो वा राजन्यो वैश्यो वा ब्रह्मसम्भव सोमपेथस्तत्कलत्रं सुरां वा पिबति वहि प्रमादतस्तु तेषां वै निरये परिपादनं कुर्वन्ति यमदूतास्ते पानं कारणाय सोमुने वह्निना द्रवमाणस्य नितरां ब्रह्मसम्भव सम्भावनेन स्वस्यैव योधमोऽपि नराधमः विद्याजन्मतपोवर्णाश्रमाचारवतो नरा न वरीयसोऽपि न बहु मन्यते पुरुषाधमः स नीयते यमभटैः क्षारकरदमनामके निरयैर्वाक्षरा घोरा दुरन्तयातनाश्नुते ये वै नरा जजन्त्यन्यं नरमेधेन मोहिताः श्रियोऽपि वा नरपशुं खादन्त्यत्र महामुने पशवो नीतास्ते तु यमसद्मनि सङ्गताः सौनिका एव ते सर्वे विदार्य शितधारया असरुप्यबन्धिरुद्यन्ति गायन्ति बहुधा मुने यथेह मांसभोक्तारः पुरुषादा दुरासदाः अनागसोऽपि येरण्ये ग्रामे वा ब्रह्मपुत्रग वैश्रम्भकैरुपसृतान् विश्रम्भय्य जिजीविषून् शूलसूत्रा दशपुरोतान् क्रीडनोत्कारकानिव पातयन्ति च ते प्रेत्य शूलपाते पतन्ति शूलादिषु प्रोत्तदेः क्षत्रुभ्यां चाति पीडिताः दिग्मण्डुतुण्डैः कङ्कबकैरितरश्चेतश्च ताडिताः पीडिता आत्मशमलं बहुधा संस्मरन्ति ये भूतान्युद्विवेजयन्ति नरा उल्बणनवृत्तयः यथा सर्पादिकास्तेऽपि नरके निपतन्ति दण्डशूकाभिधाने च यत्रोत्तिष्ठन्ति सर्वतः पञ्चाननभक्तमुखा ग्रसन्ति नरकागता न यथा विलेशया विप्रक्रूरबुद्धिसमन्विता ये वटेषु कुसूलादिगृहाशु निरुन्दन्ते तानमुत्रोद्यतकराः कीनाशपरिसेवकाः ते स्वेवोपविशित्वा च सगरेण च वह्निना धूमे च निरुन्धन्ति पापकर्मरता नरानो कामकर्म रतान्नरान् यो तिथीन् 21 श्लोकप्रारम्भः यो तिथीन् समयप्राप्तान् दिधक्षुरिव चक्षुषा पापेनेहालो लोकयेच्च स्वयं गृहपतिर्द्विजः तस्यापि पापदृष्टेरि निरयेयमकिङ्कराः अक्षीणी वज्रतुण्डाये कङ्काः काकपटादयः गृध्राः कुर्वतराश्चापि प्रसह्योत्पाटयन्ति य आढ्याभिमतिर्याति अहङ्कृत्याति गर्वितः तिर्यक्प्रेक्षण एवात्राभिषङ्गी नराधमः चिन्तयार्थस्य सर्वत्र यतिव्ययवस्वरूपः शुष्यधृदयवक्त्रश्च निर्वृत्तिं नैव गच्छति ग्रहवद्रक्षते चार्थं सप्रेतो यमकिङ्करैः शुचिमुखे च नरके पात्यते निजकर्मणा वित्तग्रहं च पुरुषं वायवा इग्वजम्यकाः किङ्कराः सर्वतोऽङ्गेषु सूत्रैः परिवरन्ति एते बहुविधा विप्र नरकाः पापकर्मणां नराणां शतशः सन्ति यातनास्थानभूमयः सहस्रशोऽपि देवर्षे उक्तानुक्तां सताभिः विशान्ति नरकानेतान्यातना बहुलान् तथा धर्मपराश्चापि लोकान् यान्ति सुखोद्गतान् स्वधर्मो बहुधा गीतो यथा तव महामुने देवी भोजनरूपो हि देव्याराधनलक्षणः येनानुतिष्ठमात्रेण नरो न नरकं व्रजेत सा देवी भवपाथोग्धे पाथोधेर्धर्त्री
पूजिता नृणाम् श्रीमद्देवी मावदे अष्टमस्कन्धे त्रयोविंशोऽध्याय जय जगदम्बोदयो जय जगदम्बोदयस्तु हरये नमः वयं ह्रीं क्लीं चामुण्डविचे नारदवाच धर्मस्य कीदृशस्तात् दिव्याराधनलक्षणः कथमाराधिता देवी सा ददाति परं पदम् आराधनविधि को वा कथम् आराधिता कदा केन सादरगणका दुर्गा त्राणप्रदा भवेत् श्रीनारायणवाच देवर्षे शृणुचित्तैकग्राकेण मे विदुषां वरः यथा देवर्षे शृणुचित्तैकाग्रेण मे विदुषां वरः यथा प्रसिद्धति दिवि धर्माराधनतः स्वयं देवर्षे शृणुचित्तैकाग्रेण मे विदुषां वरो यथा प्रसिद्धते देवी धर्माराधनतः स्वयं स्वधर्मो यादृढप्रोक्तस्थञ्च मे दृढुशारद अनादाविवदङ्कारे देवी सम्पूजिता परिपालयते घोरसङ्कटादिषु सामुने सा देवी पूज्यते लोकैर्यथावत् तद्विधिं शृणु प्रतिपत्तिथि मासाद्य देवी माज्येन पूजयेत् व्रतं दद्यात् ब्राह्मणाय रोगहीनो भवेत् तृतीयायां शर्करया पूजेत् जगदम्बिकां शर्करां प्रददति विप्रे दीर्घायुर्जायते नरः तृतीया दिवसे दिव्ये दुग्धं पूजनकर्मणि क्षीरं दत्त्वा द्विजाग्र्याय सर्वदुःखादिको भवेत् चतुर्थ्यां पूजने पूपा देय्या देव्यै द्विजाय च अपूपा एव दातव्या न विघ्नैरपि पूयते पञ्चम्यां कदली जातं फलं देव्ये निवेदयेत् तदेव ब्राह्मणे देयं मेधावान् पुरुषो भवेत् षष्ठी तिथौ मधुप्रोक्तं देवी पूजनकर्मणि ब्राह्मणाय च दातव्यं मधुकान्तिर्यतो भवेत् सप्तम्यां गूढनैवेद्यं देव्ये दत्त्वा द्विजाय च गूढं दत्त्वा शोकहीनो जायते द्विजसत्तमो नारिकेलमथाष्टम्यां देव्यै नैवेद्यमर्पयेत् ब्राह्मणाय प्रदातव्यं तापहीनो भवेन्नरः नवम्यां लाजमम्बाये चापर्ये चार्पयित्वा द्विजाय च दत्त्वा सुखादिको भूयादिह लोके परत्र च दशम्याम् अर्पयित्वा तु देव्यै कृष्णतिलान्मुने ब्राह्मणाय प्रदत्त्वा तु यमलोकाद्भयं हि एकादशान्तरि तथा देव्ये चार्पयते तु यः ददाति ब्राह्मणाय तद्देवी प्रियतमो भवेत् द्वादशां पृथुकान् देव्यै दत्त्वाचार्याय यो ददेत तानेव च मुनिश्रेष्ठ स देवी प्रियतां व्रजेत त्रयोदशां च दुर्गायै चणकान् प्रददाति च तानेव दत्त्वा विप्राय प्रजासन्तातिमान् भवेत् चतुर्दश्यां च देवर्षे देव्यै सुसक्तून् प्रयच्छति तानेव दद्याद् विप्राय शिवस्य दयितो भवेत् पायसं पूर्णमादित्यामपर्णायै प्रयच्छति ददाति च द्विजाग्र्याय पितॄनुद्धरते किलान् तत्तिथवनं प्रोक्तं देवी प्रीते महामुने तत्तत्तिथ्युक्तवस्तूनाम् अशेषारिष्टनाशनम् रविवारे पायसञ्च नैवेद्यं परिकीर्तितं सोमवारे पयः प्रोक्तं भौमे च कदलीफलम् बुधवारे च सम्प्रोक्तं नवनीतन्नवन्द्विज गुरुवारे शर्कराञ्च स्थितां भार्गववासरे शनिवारे घृतं गव्यं नैवेद्यं परिकीर्तितं सप्तविंशतिनक्षत्र नैवेद्यं श्रूयतां मुने घृतं तिलं शर्कराञ्च दग्धिदुग्धं किलाटकं दधिकूर्चिं मोदकञ्च फेणिकां घृतमण्डलं कंसारं वटपत्रं च घृतपूरमतः परं वटकं कोकरसं पूर्णं मधुसूरणं गुडं पृथुकदाख्रे च खर्जूरं चैव चारकम् अपूपं नवनीतं च मुद्गं मोदक एव च मातुलिङ्गमिति प्रोक्तं नैवेद्यं च नारद विष्कम्भादिषु योगेषु प्रवक्ष्यामि निवेदनं पदार्थानां कृतेष्वेषु प्रीणाति जगदम्बिका गुडं मधुघृतं दुग्धं नवनीतं करकटीं च कुष्माण्डं चापि मोदकं पनसङ्कदलं जम्बूफलताम्रफलं नारङ्गं दाडितं चैव बदरीफलमेव च धात्रीफलं पायसं च पृथुकं चणकं तथा नारायण नारिकेलं जम्बफलं कसेरं सूरणं तथा एतानि क्रमशो विप्र नैवेद्यानि शुभानि च विष्कम्भादिषु योगेषु निर्णीतानि मनीषिभिः अथ नैवेद्यमाख्यास्ये करणानां पृथङ् मुने कंसारं मण्डकं फेणी मोदकं वटपत्रकं लड्डुकं घृतपूरं च तिलन्दरिघृतं मधु कारणानामिदं प्रोक्तं देवी नैवेद्यमादरात् अध्यान्नत्सं प्रवक्ष्यामि देवी प्रीतिकरं परं विधानं नारदमुने शृणु तत्सर्वमादरतः चैत्रशुद्धतृतीयायां नरो मधुकवृक्षकं विधानं नारदमुने शृणु तत्सर्वमादृता चैत्रशुद्धतृतीयायान्नरो मधुकवृक्षकं पूजयेत् पञ्चखाद्यं च नैवेद्यम् उपकल्पयेत् एवं द्वादशमासेषु शुक्लपक्षे विधानेन नैवेद्यमभिदद्महे वैशाखमासे नैवेद्यं गुडयुक्तं च नारद ज्येष्ठमासे मधुप्रोक्तं देवी प्रीत्यर्थमेव तु आषाढे नवतीतं च मधुकस्य निवेदनाम् श्रावणे दधिनैवेद्यं भाद्रमासे च शर्करा आश्विने पायसं प्रोक्तं कार्तिके पयोत्तमं मार्गे पेण्युत्तमा प्रोक्ता पौषे च दधिकूर्चिका
मागे मासे च नैवेद्यं घृतं सव्यं समाहरे नारिकेलं च नैवेद्यं फाल्गुने परिकीर्तितम् एवं द्वादश नैवेद्यर्मासे च क्रमतोर्चेत मङ्गला वैष्णवी माया कालरात्रिर्दुरत्या मामया मतंगी च काली कमलवलवासिनी शिवा सहस्रचरणा सर्वमंगलस्वरूप संवर सर्वमंगलरूपिणी शिवा स नारायण एभिर्नाम पदैर देवी मधुके मधुके परिपूर्ण तदस्तु वी तदेवेशीं मधुगस्तां महेश्वरीं सर्वकाम समृद्ध्यर्थं व्रतपूर्णत्व सिद्धये नमः पुष्करणे इंद्राय जगद्धात्रे नमोस्तुते माहेश्वर्ये महादेवे महामंगलमूर्तये परमापापहन्ते च परमार्गप्रदायिने परमेश्वरी प्रजापतेः परब्रह्मस्वरूपिणी मददात्री मदोन्मत्ता मानगम्या महोन्नता मनस्विनी मुनिध्येया मार्तण्डसहचारिणी मनस्विनी मुनिध्येयामातण्डसहचारिणी जया लोककरी लोकेश्वरी प्राज्ञे प्रलयाम्बुधसन्निभे महामोह प्रलयाम्बुधसन्निभे महामोह विनाशा महामोह विनाशार्थं पूजिता शिशुराश्रयी यमलोका भावकर्त्री यमपूज्या यमाग्रजा यमनिग्रह रूपा च यजनीये नमो नमः समस्वभावा सर्वेशे सर्वसंगविवर्जिता संगनाशकरी काम्यरूपा कारुण्यविग्रहा कंकालग्रूरा कामाक्षी मीनाक्षी मर्मभेदिनी माधुर्यरूपशीला च मधुरस्वरपूजिता महामन्त्रवती मन्त्रगम्या मन्त्रप्रियङ्करे मनुष्यमानसगमा मन्मथारि प्रियङ्करी नारायण अश्वत्थवटनिम्बाम्र कपित्तकबदरीगदे वनसारक गरीरादि क्षीरवृक्षस्वरूपिणी स्वरूपिणी पंचपंचाशत श्लोक प्रारंभ दुग्धवल्ली निवासा दुग्धवल्ली निवासार्हे दयनीके दयनीये दयादिके दाक्षिण्य करुणारूपे जय सर्वज्ञ वल्लभे एवं स्तवेन देवेशीं पूजनान्ते सुविददां व्रतस्य सकलं पुण्यं लभते सर्वदा नरः नित्यं पठते स्तोत्रं देवी प्रीतिकरन्दरा आधिव्याधि भवन्नास्ते रिपुभिर्नयसि अर्थार्थे अर्थमाप्नोति धर्मार्थी धर्ममाप्नुयात् कामानवाप्नुयात् कामी मोक्षार्थी मोक्षमाप्नुयात् ब्राह्मणो वेद संपन्नो विजयी क्षत्रियो भवेत वैश्यश्च धान्याढ्यो भवेत् शूद्रसुखारिका स्तोत्र वेद श्राद्ध काले नारायण यः पठेत् वेदो नरः पितॄणामक्षया तृप्तिर्जायते कल्पवर्धिनी एवमाराधनं देव्या समुक्तं सुरपूर्तं यः करोति नरो भक्त्या स देवी लोकभाग् भवेत् देवी पूजनतो विप्र सर्वे कामा भवन्ति हि सर्वपापहते शुद्धा मतिरन्ते प्रजायते यत्र यत्र भवेत् पूज्यो मान्यो मानधनेशो जायते जगदम्बाया प्रसादेन विरञ्चितो नरकाणान्न तस्यास्ति भयं स्वप्नेऽपि कुत्रचितो महामाया प्रसादेन पुत्रपौत्रादिवर्धनः देवी भक्तो भवत्येव नात्र कार्या विचारणा इत्येवं तेनमाख्यातं नारकोद्भारलक्षणम् पूजनं महादेव्या सर्वमङ्गलकारकं मधुकपूजनं तद्वद्मासानाङ्ग्रमदो मुने सर्वं समाचरेद्यस्तु पूर्णं मधुकाभयं न तस्य रोगबाधादि भयमुद्ध्वतेन को अथान्यदपि वक्ष्यामि प्रकृते पञ्चकम्बरं नाम्ना रूपेण चोत्पत्ता जगदानन्ददायका साङ्ख्यानं च समाहात्म्यं प्रकृते पञ्चकम्बुने कुतूहलकरं चैव शृणु मुक्तिविधायकम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशदादर्यां संहितायामष्टमस्कन्धे देवी पूजनविधिनिरूपणं नाम चतुर्विंशोऽध्याय अष्टमः जय जगदम्ब उदयोऽस्तु ॐ ऐं ह्रीं क्लीं जम्बे देवी भागवत महापुराणं नवमस्कन्धा अथ प्रथमोऽध्यायः श्रीनारायणवाच गणेशजननी दुर्गा राधा लक्ष्मी सरस्वती सावित्री च सृष्टिविधौ प्रकृतेः पञ्चधा स्मृता नारद उवाच अविर्बभूव सा केन गावा सा ज्ञानिनां वर किं वा लक्षणं जातो बभूव पञ्चधा कथा सर्वासां चरितं पूजाविधानं गुण ईप्सितः अवतारः कुत्र य कस्यास्तन्मे व्याख्यातुमर्हसि नारायण उवाच प्रकृते लक्षणं वत्स को वा वक्तुं क्षमो भवेत् किञ्चित् तथा विवक्ष्यामि यच्छ्रुतं धर्मवक्त्रतः प्रकृष्टवाचकः प्रश्च कृतिश्च सृष्टिवाचकः सृष्टौ प्रकृष्टाया देवी प्रकृते सा प्रकीर्तिता गुणे सत्त्वे प्रकृष्टे च प्रशब्दो वर्तते श्रुतः मध्यमे रजते कृश्च तिशब्दस्तमसि त्रिगुणात्मस्वरूपाया सा च शक्तिसमन्विता प्रधाना सृष्टिकरणे प्रकृतिस्तेन कथ्यते प्रथमे वर्तते प्रश्च कृतिश्च सृष्टिवाचकः सृष्टेरादौ च या देवी प्रकृतिः सा प्रकीर्तिता योगेनात्मा सृष्टिविधौ सृष्टिविधौ द्विधा रूप बभूवसः उमांश्च दक्षिणार्धाङ्गो वामार्धा प्रकृतिस्मृता सा च ब्रह्मस्वरूपा च नित्या सा च सनातनी यथात्मा जलता शक्तिर्यथाग्नौ दाहिका स्थिता अत एव हि योगीन्द्रये स्त्रीपुंभेदो न मन्यते सर्वं ब्रह्ममयं ब्रह्मन् शश्वदपि नारदो स्वेच्छा सर्वं ब्रह्ममयं ब्रह्मन् ब्रह्मन् छठस्वदपि नारदो
सर्वं ब्रह्ममयं ब्रह्मन् शश्वत् सदपि नारदो स्वेच्छामय स्वेच्छया च श्रीकृष्णस्य सृषुक्षया सा विर्बभूव सा मूलप्रकृतिरीश्वरी तदाज्ञया पञ्चविधा सृष्टिकर्मविभेदिका अथ भक्तानुरोधाद्वा भक्तानुग्रहविग्रहा गणेशमाता दुर्गाया शिवरूपा शिवप्रिया नारायणी विष्णुमाया पूर्णब्रह्मस्वरूपिणी ब्रह्मादिदेवैर्मुनिभिर्मनोभिः पूजिता सुधा सर्वाधिष्ठातृदेवी सा सर्वरूपा सनातनी सर्वधत्यपुण्यकीर्तिर्यशो मङ्गलदायिनी सुखमोक्षहर्षदात्री शोकार्ति दुःखनाशिनी शरणागतदीनार्दपरित्राणपरायणा तेजस्वरूपा परमात्मधिष्ठातृदेवता सर्वशक्तिस्वरूपा च शक्तिरीश च सन्तनं सिद्धेश्वरी सिद्धिरूपा सिद्धिदा सिद्धिरीश्वरी बुद्धिर्निद्राक्षुतिपासा छाया तन्द्रादया स्मृतिः जातिः क्षान्तिश्च भ्रान्तिश्च शान्तिः कान्तिश्च चेतना तुष्टे पुष्टिर्माया तथैव च सर्वशक्तिस्वरूपा सा कृष्णस्य परमात्मनः श्रुतौ श्रुतगुणश्चातिस्वल्पो यथागमं गुणोऽस्त्यनन्तोऽनन्ताया अपराञ्च निशामयो शुद्धसत्त्वस्वरूपाया पद्मासा परमात्मनः सर्वसम्पत्स्वरूपा सा ततिष्ठिष्ठातृदेवता कान्ता दान्ता शान्ता च सुशीला सर्वमङ्गला लोभमोहकामरोषो मदाहङ्कारवर्जिता भक्तानुक्तापत्युश्च सर्वाभ्यश्च पतिव्रता प्राणतुल्या भगवत प्रेमपात्रं प्रियं वदा सर्वसस्यात्मिका देवी जीवनोपायरूपिणी महालक्ष्मीश्च वैकुण्ठे पतिसेवारता सती स्वर्गलक्ष्मी च राजलक्ष्मी च राजसु गृहेषु गृहलक्ष्मी च मर्त्यानां गृह्णान्तदा सर्वप्राणिचिद्रव्येषु शोभारूपा मनोहरा कीर्तिरूपा पुण्यवतां प्रभारूपा नृपेषु वाणिज्यरूपा वणिजां पापिनां कलहाङ्गुरादया रूपा जगदिता वेदोक्ता सर्वसम्मता सर्वपूज्या सर्ववन्द्या चान्यां मत्तो निशामयो वाग्बुद्धिविज्ञानाधिष्ठात्री च परमात्मनः सर्वविद्यास्वरूपा या सा च देवी सरस्वती सा बुद्धिः कविता मेधा प्रतिभा स्मृतिना नृणाम् नानाप्रकारसिद्धान्तभेदार्थकलनामतः व्याख्याबोधस्वरूपा च सर्वसन्देहभञ्जिनी विचारकारिणी ग्रन्थकारिणी शक्तिरूपिणी स्वरसङ्गीतसन्धान तालकारणरूपिणी विषयज्ञानवाग्रूपा प्रतिविश्वोपजीविनी व्याख्यावादकरी शान्ता वीणा पुस्तकधारिणी शुद्धसत्त्वस्वरूपा च सुशीला श्रीहरिप्रिया हिमचन्दनकुन्देन्दु कुमुदाम्भोजनसन्निभा यजन्ति परमात्मानं श्रीकृष्णं रत्नमालया तपस्वरूपा तपसां फलदात्री तपस्विनां सिद्धिविद्यास्वरूपा च सिद्धिसर्वसिद्धिप्रदा सदा यया विना तु विप्रौ गोमुखो मृतमयः सदा देवी तृतीया गदिता श्रुत्युक्ता जगदम्बिका यथागमं यथा किञ्चिदपरान् त्वं निबोध मे माता चतुर्णां वर्णानां वेदाङ्गानां च सन्धतां सन्ध्यावन्दनमन्त्राणां तन्त्राणां च विचक्षणा विजातिजातिरूपा च जपरूपा तपस्विनी ब्रह्मण्यतेजोरूपा च सर्वसंस्काररूपिणी पवित्ररूपा सावित्री गायत्री ब्रह्मणप्रिया तीर्थानि यस्याः संस्पर्शं वाञ्छते ह्यात्मशुद्धये शुद्धस्फटिसङ्काशा शुद्धसत्त्वस्वरूपिणी परमानन्दरूपा च परमा च सनातनी परब्रह्मस्वरूपा च निर्वाणपददायिनी ब्रह्मतेजो मयि शक्तिस्तदश्रेष्ठा यत्पादरथापूतं जगत्सर्वं च नारदो देवी चतुर्थी कथिता पञ्चमी वर्णयामि ते पञ्चप्राणादिदेवी या पञ्चप्राणस्वरूपिणी प्राणादिकप्रियतमा गर्भाभ्यसुन्दरी परा सर्वयुक्ता च सौभाग्यमानिनी गौरवान्विता वामाङ्गार्धस्वरूपा च गुणेन तेजसा समावरा सारभूता परमाद्या सनातनी परमानन्दरूपा च धन्या मान्या च पूजिता रासक्रीडाधिदेवी श्रीकृष्णस्य परमात्मनः रासमण्डलसम्भूता रासमण्डलमण्डिता रासेश्वरी सुरसिका रासावासनिवासिनी गोलोकवासिनी देवी गोपीवेशविदायिका परमाह्लादरूपा च सन्तोषहर्षरूपिणी निर्गुणा च निराकारा निर्लिप्तात्मस्वरूपिणी निरहङ्कारा भक्तानुग्रहविग्रहा दृष्टिदृष्टा न सा चेशैः सुरेन्द्रैर्मुनिपुङ्गवैः वह्निशुद्धां शुकधरा नानालङ्कारभूषिता कोटिचंद्रप्रभा पुष्ट सर्वश्री श्रीरुण्णभक्तिदासे गोकरा च सर्वसम्पदा अवतारे च वाराहे वृषभानुसुता च या यत्पादपद्मसंस्पर्शात् पवित्रा च वसुन्धरा माधविर्दृष्टाया सर्वैर्दृष्टा च भारते श्रीरत्नदारसम्भूता कृष्णपक्षस्थले यथाम्बरे नवघने लोला सौदामनि मुने षष्टिवर्षसहस्राणि प्रदप्तं ब्रह्मणा पुरा यत्पादपद्मनकरदृष्टये चात्मशुद्धये न च दृष्टं च स्वप्नेऽपि प्रत्यक्षस्यापि का
तेनैव तपसा दृष्टा भुवि वृन्दावने वने कथिता पञ्चमी देवी साराधा च प्रकीर्तिता रूपा कलारूपा कलांशांशांशसम्भवाः प्रकृते प्रतिविश्वेषु देव्यश्च सर्वयोजिताः परिपूर्णतमाः पञ्चविद्यादेव्यः प्रकीर्तिताः यायाः प्रधानांशरूपा वर्णयामि निशामयो प्रधानांशस्वरूपा सा गंगा भुवन पाविनी विष्णुविग्रहसम्भूता ध्रुवरूपा सनातनी पापि पापे दमदाहाय ज्वलदग्निस्वरूपिणी सुखस्पर्शा स्नानपानैर्निर्वाणपददायिनी गोलोकस्थान प्रस्थान सुखसोपानरूपिणी पवित्ररूपा तीर्थानां सरिताञ्च परावरा शम्भुमौलिजटा मेरुमुक्ता पङ्क्तिस्वरूपिणी तपःसम्पादिनी सद्यो भारतेषु तपस्विना चन्द्रपद्मक्षीरनिभा शुद्धसत्त्वस्वरूपिणी निर्मला निरहङ्कारा साध्वी नारायणप्रिया प्रधानांशस्वरूपा च तुलसी विष्णुकामिनी विष्णुभूषणरूपा च विष्णुपादस्थिता सती ततः सङ्कल्पपूजादि सङ्गसम्पादिनी मुने सारभूता च पुष्पाणां पवित्रा पुण्यदा सदा दर्शनदर्शनाभ्यां च सद्यो निर्वाणदायिनी कलौ कलुषशुष्केदमदहनायाग्निरूपिणी यत्पादपद्मसंस्पर्शात् सद्यः पूता वसुन्धरा यस्पर्शदर्शने चैवेच्छन्ति तीर्थानि शुद्धये यया विना न विश्वेषु सर्वकर्म च निष्फलं मोक्षदाया मुमुक्षूणां कामिनी सर्वकामदा कल्पवृक्षस्वरूपाय भारते वृक्षरूपिणी भारतीनां प्रीणनाय जाताया परदेवता प्रधानांशस्वरूपाय मनसा कश्यपात्मजः शङ्करप्रियशिष्या च महाज्ञानविशारदा नागेश्वरस्यानन्तस्य भगिनी नागपूजिता नागेश्वरी नागमाता सुन्दरी नागवाहिनी नागमाता सुन्दरी नागवाहिनी नागेन्द्रगणसंयुक्ता नागभूषणभूषणा नागेन्द्रवन्दिता सिद्धा योगिनी नगशायिनी विष्णुरूपा विष्णुभक्ता विष्णुपूजापरायणा तपस्वरूपा तपसां फलदा त्रितपस्विनी दिव्यां त्रिलक्षवर्षं च तपस्तप्त्वा च या हरेः तपस्विनीषु पूज्या च तपस्विषु च भारते सर्वमन्त्रादिदेवी च ज्वलन्ति ब्रह्मतेजसा ब्रह्मस्वरूपा परमा ब्रह्मभावनतत्परा जरत्कारुमुनेः पत्नी कृष्णांशस्य पतिव्रता आस्तिकस्य मुनेर्माता प्रवस्य तपस्विनां प्रधानांशस्वरूपा या देवसेना च नारद मातृका सुपूज्यतमा सा षष्ठी च प्रकीर्तिता पुत्रपौत्रादिदात्री च धात्री जगदां सती षष्ठांशरूपा प्रकृतेस्तेन षष्ठी प्रकीर्तिता स्थाने शिशूनां परमा वृद्धरूपा च योगिनी पूजा द्वादशमासेषु यस्या विश्वेषु सन्तता पूजा च सूतिकागारे पुरा षष्ठदिने शिशोः एकविंशतिमे चैव पूजा कल्याणहेतुकी मुनिभिर्नमिता चैषा नित्यकामाप्यतः परा मातृका च दयारूपा शश्वद्रक्षणकारिणी जले स्थले चान्तरिक्षे शिशूनां सद्मगोचरे प्रधानांशस्वरूपा च देवी मङ्गलचण्डिका प्रकृतेर्मुखसम्भूता सर्वमङ्गलदा सदा सृष्टौ मङ्गलरूपा च संवारे कोपरूपिणी तेन मङ्गलचण्डी सा पण्डितैः परिकीर्तिता प्रतिमङ्गलवारेषु प्रतिविश्वेषु पूजिता पुत्रपौत्रधनैश्वर्य यशो मङ्गलदायिनी परितुष्टा सर्ववाञ्छा प्रदात्री सर्वयोषिता दृष्टाक्षणेन संहर्तुं शक्ता विश्वं महेश्वरी प्रधानांशस्वरूपा सा काली कमललोचना दुर्गा ललाटसम्भूतारणे शुम्भनिशुम्भयोः दुर्गान्धा दुर्गार्धांशस्वरूपा सा गुणेन तेजसा कोटिसूर्यसमा जुष्ट पुष्टजाज्वलविग्रहा प्रधाना सर्वशक्तीनां बला बलवती परा सर्वसिद्धिप्रदा देवी परमा योगरूपिणी कृष्णभक्ता कृष्णतुल्या तेजसा विक्रमैर्गुणैः कृष्णभावनया कृष्णवर्णा सनातनी संहर्तुं सर्वब्रह्माण्डं शक्ता निःश्वासमात्रतः रणन्दैत्यसमन्दस्य क्रीडया लोकशिक्षया धर्मार्थकाममोक्षांश दातुं शक्ता च पूजिता ब्रह्मादिभिः स्तूयमाना मुनिभिर्नरैः प्रधानांशस्वरूपा सा प्रकृतेश्च वसुन्धरा रूपा सर्वेषां सर्वदस्या प्रकीर्तिता रत्नाकरा रत्नगर्भां सर्वरत्नाकराश्रया प्रजाभिश्च प्रजेशैश्च पूजिता वन्दिता सदा सर्वोपजीव्यरूपा च सर्वसम्पद्विधायिनी यया विना जगत्सर्वं निराधारं चराचरं प्रकृतिशकलायास्तानि बोधमुनीश्वर यस्य च या पत्नी तत्सर्वं वर्णयामि ते स्वाहा देवी वन्निपत्नी प्रतिविश्वेषु पूजिता या विना हविर्दानन्दग्रहीतुं सुराः क्षमाः दक्षिणा यज्ञपत्नी च दीक्षा सर्वत्र पूजिता यया विना हि विश्वेषु सर्वकर्म हि निष्फलं सदा पितॄणां पत्नी च मुनिभिर्नरैः पूजिता पितृदानं मे निष्फलं च या विना स्वस्य देवी वायुपत्नी प्रतिविश्वेषु पूजिता आदानं च प्रदानं च निष्फलं च यया विना
पुष्टिर्गणपते पत्नी पूजिता जगति तले या विना परीक्षीणा पुमांसो योषितेऽपि च अनन्तपत्नी दृष्टिश्च पूजिता वन्दिता भवेत् यया विना न सन्दृष्टाः सर्वलोकाश्च सर्वतः ईशानपत्नी सम्पत्ते पूजिता चन्द्रसुरैर्नरैः सर्वे लोका दरिद्राश्च विश्वेशया विना सुधे कपिलपत्नी च सर्वैः सर्वत्र पूजिता सर्वलोका अधैर्याश्च जगत्सुचया विना सत्यपत्नी सती मुक्तैः पूजिताश्च जगत्प्रिया यया विना भवेल्लोको बन्धुता रहितः सदा मोहपत्नी दया सा द्वे पूजिता च जगत्प्रिया सर्वे लोकाश्च सर्वत्र निष्फलाश्च यया विना पुण्यपत्नी प्रतिष्ठा सा पूजिता पुण्यदा सदा यया विना जगत्सर्वं जीवन्मृतसमं मुने सुकर्मपत्नी संसिद्धा कीर्तिरधन्ये च पूजिता यया विना जगत्सर्वं यशो हीनं मृतं यथा क्रियातुद्योगपत्नी च पूजिता सर्वसम्मता यया विना जगत्सर्वं विदीनं च नारदो अधर्मपत्नी मिथ्या सा सर्वदूर्तैश्च पूजिता यया विना जगत्सर्वमुच्छिन्नं विधिनिर्मितं सत्ये अदर्शनाया च त्रेतायां सूक्ष्मरूपिणी अर्धावयवरूपा च द्वापरे च संवृता कलौ प्रभा महाप्रकल्पा च सर्वत्र व्यापिका कपटेन समं भ्रात्रा भ्रमते च गृहे गृहे शान्तिर्लज्जा च भार्ये द्वे सुशीलश्च च पूजिते याभ्यां विना जगत्सर्वमनुमत्तमिव नारद ज्ञानसृजरो भार्या च बुद्धिर्मेधा धृतिस्तदा याभिर्विना जगत्सर्वं मूढं मत्तसमं सदा मूर्तिश्च धर्मपत्नी सा कान्तिरूपा मनोहरा परमात्मा च विश्वगो निराधारो यया विना सर्वत्र शोभारूपा च लक्ष्मीर्मूर्तिमती सती श्रीरूपा मूर्तिरूपा च मान्या धन्याति पूजिता कालाग्ने रुद्रपत्नी च निद्रा सा सिद्धयोगिनी सर्वे लोका समाचन्नाया योगेन रात्रिषु कालसरिद्रो भार्या च सन्ध्या रात्रिर्दिनानि च याभिर्विना विधाता च संख्यां कर्तुं न शक्यते क्षुत्पिपासे लोभभार्ये धन्ये मान्ये च पूजिते याभ्यां व्याप्तं जगत्सर्वं नित्यं चिन्तातुरं भवेत् प्रभा च दाहिका चैव द्वे भार्ये तेजसस्तथा याभ्यां विना जगद्रष्टा विधातुं च न हीश्वरः कालकन्ये मृत्युचरे प्रज्वारस्य प्रिया प्रिये याभ्यां जगच्चमुच्छिन्नं विधात्रा निर्मितं विधौ निद्रा कन्या च तन्द्राजा प्रीतिरन्या सुखप्रिया याभ्यां व्याप्तं जगत्सर्वं विधिपुत्र विधेर्विधौ वैराग्यस्य च ते द्वे भार्ये श्रद्धाभक्तिश्च पूजिते याभ्यां जगत्सर्वं यज्जीवन्मुक्तिमन्मुने अदितिर्देवमाता च सुरभि जगवाम्ब्रसु दिदेश्च दैत्यजनने गद्रोश्च विनतादनुः उपयुक्ता सृष्टिविधाभेतास्तु कीर्तिताः कलाः कला अन्या सन्ति बहुवस्तासु कश्चिन्निबोध मे रोहिणी चन्द्रपत्नी च संज्ञा सूर्यस्य कामिनी शतरूपा भार्या शचीन्द्रस्य च गिहिनी तारा बृहस्पतेर्भार्या वसिष्ठस्याप्यरुन्धती अहल्या गौतमश्रीसाप्यनसूया त्रिकामिनी देवहूति कर्दमस्य प्रसूतिर्दक्षकामिनी पितॄणाम् मनसि कन्या मेनका साम्बिका प्रसूः लोपामुद्रा ददा कुन्दी कुबेरकामिनी तथा वर्णानि प्रसिद्धा च बलैर्विन्द्यावलिस्तथा कान्ता च नमयन्ती च यशोदा देवकी तथा गान्धारी द्रौपदी शैव्या सा च सत्यवती प्रिया वृषभानुप्रिया साध्वी राधा माता कुलोद्वहा मन्दोदरी जगन्सुल्या सुभद्रा कौरवी तथा रेवती सत्यभामा च कालिन्दी लक्ष्मणा तथा जाम्बवती नागनजितिर्मित्रविन्दा तथा परा लक्ष्मणा रुक्मिणी सीता स्वयं लक्ष्मी प्रकीर्तिता काली योजनगन्धा च व्यासमाता महासती बाणपुत्री तदोषा च चित्रलेखा च तत्सखी प्रभावती भानुमती तथा मायावती सती रेणुका च भृगोर्माता राममाता च रोहिणी एकनन्दा च दुर्गा सा कृष्णभगिनी सती भव्यसत्यकला चैव प्रकृतेरेव भारते याश्च ग्रामदेव्यस्युस्ताः सर्वाः प्रकृतेः कलांशांशांशसम्भूता प्रतिविश्वेषु योषितः योषिता मम मानेन प्रकृतेषु पराभवः ब्राह्मणे पूजिता येन पतिपुत्रपति सती प्रकृतेः पूजिता तेन वस्त्रालङ्कारचन्दनैः कुमारे चाष्टवीर्यवर्षीया वस्त्रालङ्कारचन्दनैः पूजिता येन विप्रस्य प्रकृतिस्तेन पूजिता सर्वा प्रकृतिसम्भूता उत्तमादमध्यमाः सत्त्वांशांश्चोत्तमाज्ञेयाः सुशीलाश्च पतिव्रताः मध्यमा रजसश्चांशास्ताश्च भोग्या प्रकीर्तिताः सुखसम्भोगवश्याश्च स्वकार्ये तत्परः सदा अधमास्तमसाश्चांश अज्ञात
अधमास्तमसश्चांशात् ज्ञातकुलसम्भवाः दुर्मुखाः कुलः धूर्ताः स्वतन्त्राः कलहप्रियाः पृथिव्यां कुलटायाश्च स्वर्गे चाप्सरसाङ्गणाः प्रकृते समशांशाश्च भूशल्यः परिकीर्तिताः एवं निगदितं सर्वं प्रकृते रूपवर्णनम् ताः सर्वा पूजिता पृथिव्यां पुण्यक्षेत्रे च भारते पूजिता सुरधेनादौ दुर्गा दुर्गार्तिनाशिनी ततः श्रीरामचन्द्रेण रावणस्य वधार्थिना तत्पादा जगदां माता पश्चात् जगतां माता त्रिषु लोकेषु बुधा जातादौ दक्षकन्याया निहत्य दैवदानवान् ततो देहं परित्यज्य यज्ञे भर्तुश्च निन्दया यज्ञे हिमवतः पत्न्यां लेभे पशुपतिं पतिं गणेशश्च स्वयं कृष्णस्कन्दो विष्णुकुलोद्भवः बभूवतुस्तौ तनयौ पश्चात् तस्याश्च नारदौ लक्ष्मीर्मङ्गलभूपेन प्रथमं परिपूजिता त्रिषु लोकेषु तत्पश्चात् देवतामुनिमानवैः सावित्री चाश्वपतिना प्रथमं परिपूजिता तत्पश्चात् त्रिषु लोकेषु देवतामुनिपुङ्गवैः आदौ सरस्वती देवी ब्रह्मणा परिपूजिता तत्पश्चात् त्रिषु लोकेषु देवतामुनिपुङ्गवैः प्रथमं पूजिता राधा गोलोके रासमण्डले पौर्णमास्यां कार्तिकस्य कृष्णेन परमात्मनः गोपिकाभिश्च गोपैश्च बालिकाभिश्च बालकैः गवाङ्गणेश्वरभ्यः च तत्पश्चादाज्ञया हरेः तदा ब्रह्मादिभिर्देवैर्मुनिभिः परयामुदा पुष्पधूपादिभिर्भक्त्या पूजिता वन्दिता सदा पृथिव्यां प्रथमं देवी स्वयत्नेनैव पूजिता शङ्करेणोपदिष्टेन पुण्यक्षेत्रे च भारते त्रिषु लोकेषु तत्पश्चादाज्ञया परमात्मना पुष्पधूपादिभिर्भक्त्या पूजिता मुनिभिः सदा कलायाः समुद्भूता पूजितास्ताश्च भारते पूजिता ग्रामदेव्यश्च ग्रामे च नगरे मुने एवं ते कथितं सर्वं प्रकृते चरितं शुभं यथागमं लक्षणं च किं भूयः श्रोतुमिच्छसि श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रनाम नवमस्कन्धे प्रकृतिचरितवर्णनं प्रथमः जय जगदम्ब उदयोस्तु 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 ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे नारद उवाच समासेन श्रुतं सर्वं देवीनां चरितं प्रभो विबोधनाय बोधस्य व्यासेन वक्तुमर्हसि सृष्टो राज्या दृष्टिविदौ कथमाविर्बभूवः कथं वा पञ्चदा भूता वद वेदविदाम्बरः भूताययां सकलया तया त्रिगुणया भवये व्यासेन तासां चरितं श्रोतुमिच्छामि साम्प्रतम् तासां जन्मानुगदनं पूजा ध्यानविधिं बुधो स्तोत्रं कवचमैश्वर्यं शौर्यं वर्णय मङ्गलम् श्रीनारायण उवाच नित्यात्मा नमो नित्यं कालो नित्यो दिशो यथा विश्वानां गोलकं नित्यं नित्यो गोलोक एव च तदेकदेशो वैकुण्ठो नम्रभागानुसारकः तथैव प्रकृतिर्नित्या ब्रह्मलीला सनातनी यथा अग्नौ दाहिका चन्द्रे पद्मे शोभा प्रभारवौ शश्वद्युक्ता न विन्ना सा तथा प्रकृतिरात्मनि विना स्वर्णं स्वर्णकारः कुण्डलं कर्तुमक्षमः विना मृडागनं कर्तुं कुलालो हि नहि ईश्वरः न हि क्षमस्तथा आत्मा च सृष्टिं स्रष्टुं तया विना सर्वशक्तिस्वरूपा सा यया च शक्तिमान् सदा ऐश्वर्यवचनश्चक्य पराक्रम एव च पराक्रम एव च तत्स्वरूपा तयोर्दात्री सा शक्तिः परिकीर्तिता ज्ञानं समृद्धिः सम्पत्तिर्यशश्चैव बलं भगः तेन शक्तिर्भगवते भगवरूपा च सा तदा तया युक्तस्तदात्मा च भगवांसेन गद्यते स च स्वेच्छामयो देवः साकारश्च निराकृतिः तेजरूपं निराकारं ध्यायन्ते योगिनः सदा वदन्ति च परं ब्रह्म परमानन्दमीश्वरः अदृश्यं सर्वद्रष्टारं सर्वज्ञं सर्वकारणं सर्वदं सर्वरूपं वैष्णवान्तन्वनमते वदन्ति चैव ते कस्य तेजस्तेजस्विना विना तेजोमण्डलमध्यस्थं ब्रह्मतेजस्विनम्बरः स्वेच्छामयं सर्वरूपं सर्वकारणकारणं मदेव सुन्दरं रूपं बिभ्रतं सुमनोहरम् किशोरवयसंशान्तं सर्वकान्नम्बरातरं नवीननीरदाभासधामैकं श्यामविग्रहम् शरमध्यान्नपदमौघो शोभामोचनलोचनं मुक्ताक्षविविन्द्यैको दन्तपङ्क्तिमनोरमाम् मयूरपेक्षचूडञ्च मालती माल्यमण्डितं सुनसंस्मितं कान्दं भक्तानुग्रहकारणं जलदग्निविशुद्धैको पीतां शुकशुशोभितं द्विभुजं मुरलीहस्तं रत्नभूषणभूषितं सर्वाधारं च सर्वेषं सर्वशक्तियुतं विभुं सर्वैश्वर्यप्रदं सर्वस्वतन्त्रं सर्वमङ्गलं परिपूर्णतमं सिद्धं सिद्धेशं सिद्धिकारकं ध्यायन्ते वैष्णवा शर्वदेवदेवं सनातनं जन्म मृत्युजराव्याधिशोकभीतिहरं परं ब्रह्मणो वयसा यस्य निमेष उपचर्यते स चात्मा सपरं ब्रह्म कृष्ण इत्यभिधीयते कृष्णस्तद्भक्तिवचनो नश्च सद्दास्य वाचकः भक्तिदास्य प्रदाताय स च कृष्णः प्रकीर्तितः कृषिश्च सर्ववचनो नकारो बीजमेव च स कृष्ण सर्वत्रटादौ शुश्रूक्षन्नेक एव च सृष्टिमुखस्तदंशेन कालेन प्रेरितप्रभुः स्वेच्छामय स्वेच्छया च द्विधा रूपो बभूव त्रिरूपो वामभागांशो दक्षिणांशः
पुमान् स्मृतः तान्ददर्श महाकामे कामाधारां सनातनः अतीव कामनीयाञ्च चारु पङ्कजसन्निभः चन्द्रबिम्बविनिद्यैक नितम्बयुगदाम्बरं सुचारु कदलीस्तम्भ निन्दितश्रोणि सुन्दरं श्रीयुक्तश्रीफलाकारस्तनयुग्ममनोरमां पुष्पचूडां सुबलितां मध्यक्षीणां मनोहरां अतीव सुन्दरीं शान्तां सस्मितां वक्रलोचनां वह्नि शुद्धाङ्कुश शुकाधारां रत्नभूषणभूषणां शश्वच्चक्षुश्च कोराभ्यां पिबन्तीं शरदं मुदा कृष्णस्य मुकुटधरं च नरकोटिविनिन्दिता कस्तूरीबिन्दुना सार्धमधश्चन्दनबिन्दुना समं समं सिन्दूरबिन्दुञ्च भालमध्ये च बिभ्रति वक्रिमं कबरीभारं मालती माल्यभूषणं रत्नेन्द्रसारहारं च ददति कान्तकामुके कोटिचन्द्रप्रभामृष्टपुष्टशोभा समन्वितां गमनेन राजहंस गज गर्वविनाशिनीं यातया सार्धं रासेषु रासमण्डले रासोल्लासे रुसुररिगो रासक्रीडाञ्चकारो नानाप्रकारशृङ्गारो मूर्तिमानिव चकार सुखसम्भोगं यावद् वै ब्रह्मणोदितम् नाना प्रकार शृंगारं मूर्तिमानिव चकार भोगम यहाँ तेच म्हटलं नारायण तदस्य परशुराम तदस्यायो नो जगद्पिता चकार वीर्या धनंच नित्यानंदेश भक्षणे गात्रतो योषिदस्तस्या सुरतान्ते च सुव्रत निस्ससार श्रमजलं श्रान्तायास्ते च सारे महाक्रमणक्लिष्टाया निःश्वासश्च बभूवः तदा ववरे श्रमजलं तत्सर्वं विश्वगोलकम् स च निःश्वासवायुश्च सर्वाधारो बभूवः निःश्वासवायुः सर्वेषां जीविनां च भवेषो बभूव मूर्तिमद्वायोर्वार्मा वामाङ्गा प्राणवल्लभा तद्वन्नी जाटरद्पुत्रा प्राणा पञ्चजीविना प्राणोपानः समानश्चो दानव्यानौ च वायवः बभूवुरेव तत्पुत्रा अधः प्राणाश्च पञ्चजो धर्मतो यातिदेव च बभूव वर्णो महान् तद्वामाङ्गाञ्च तद्माङ्गाच्च तत्पत्नी वर्णानि बभूवसा अथ सा कृष्णचिच्छक्ते कृष्णगर्भन्धधारः शतमन्वन्तरं यावज्ज्वलन्ति ब्रह्मतेजसा कृष्णप्राणादिदेवी सा कृष्णा प्राणाधिकप्रिया कृष्णससङ्गिनी शश्वत् कृष्णवक्षस्थलस्थिता शतमन्वन्तरान्ते च काले तीते तु सुन्दरी सुषावडिम्बं स्वर्णाभं विश्वाधारालयं परम् दृष्ट्वा डिम्बञ्च सा देवी हृदयेन विदूयत उत्सदर्शकोपेन ब्रह्माण्डगोलके जले दृष्ट्वा कृष्णशतत्यागमहाकारं चकार शतामन् देवीं देवेरस्तत्क्षणं च यथोचितम् यथोपद्यन्त्वया शक्तं गोपशीले च निष्ठुरे भवद्वमनत्यापि चाद्यप्रभृति निश्चिता यास्त्वदंशरूपाश्च भविष्यन्ति सुरश्रिया अनपत्याशताः सर्वास्त्वत्समा नित्ययौवना एतस्मिन्नन्तरे देवी जिह्वाग्रा सहसादराः आविर्बभूवकन्यका शुक्लवर्णा मनोहरा श्वेतवस्त्रपरिधाना वीणापुस्तकधारिणी रत्नभूषणभूषाढ्या सर्वशास्त्राधिदेवता अथ कालान्तरे सा च द्विधारूपो बभूवः वामार्धाङ्गाच्च कमला दक्षिणार्धाच्च राधिका एतस्मिन्द्रे कृष्णो द्विधारूप बभूवसः दक्षिणार्धश्च द्विभुजो वामार्धश्च चतुर्भुजः वाचवाणीं कृष्णस्तां त्वमस्य कामिनी भव अत्रैव मानिनी राधा तभवदरं भविष्यति एवं लक्ष्मीं च प्रददौ तुष्टो नारायणाय च स जगाम च वैकुण्ठं ताभ्यां सार्धं जगत्पतिः अवनपद्ये च द्वे च राधे जाते राधां च सम्भवे भूता नारायणाङ्गाच्च पार्षदा च चतुर्भुजा तेजसा वयसा रूपगुणाभ्यां च समाहरेः बभूव कमलाङ्गाच्च दासी कोट्यश्च दत्सुदा अथ गोलोकनाथस्य लोभनां विवरतो मुने भूताश्चाशङ्खगोपाश्च वयसा तेजसा समा रूपेण च गुणेनैव बलेन विक्रमेण च प्राणतुल्यप्रियाः सर्वे बभूव पार्षदा विभो राधाङ्गलोमकूपेभ्यो बभूवुर्गोपो कन्यकाः राधातुल्या च ताः सर्वा राधादास्य प्रियं वदा रत्नभूषणभूषाढ्याः शश्वस्तुशिरयौवनाः अनपत्या च ताः सर्वाः पुंसश्शापेन सन्ततम् एतस्मिन्नन्तरे विप्रो दोता कृष्णदेवता आविर्बभूव दुर्गा सा विष्णुमाया सनातनी देवी नारायणी शानाधर्मजगतिस्वरूपिणी बुद्ध्याधिष्ठात्री देवी सा कृष्णस्य परमात्मना देवीनां बीजरूपा च मूलप्रकृतिरीश्वरी परिपूर्णतमा तेजस्वरूपा त्रिगुणात्मिका सप्तकाञ्चनवर्णाभा कोटिसूर्यसमप्रभा ईशद्दास्य प्रसन्नास्य सहस्रभुजसंयुता नारायण नानाचतुरादरनिकरं बिभ्रति सा त्रिलोचना वह्निशुद्धां शुकाधाना रत्नभूषणभूषिता यस्याश्चांशांशकलया बभूवुः सर्वयोषितः सर्वे विश्वसिता लोका मोहितास्युश्च मायया सर्वैश्वर्यप्रदा त्रिज कामिनां गृहवासिनां कृष्णभक्तिव्रताया च वैष्णवानां च वैष्णवी मोक्षुणां मोक्षदात्री सुखितां सुखदायिनी स्वर्गेषु स्वर्गलक्ष्मीश गुरुलक्ष्मीर्गुरेषु च तपस्वी तपस्या च श्रीरूपा च नृपेषु च यावन्नौ दाधिकदाहिका रूपा प्रभारूपा
शोभा च भास्करे शोभारूपा च चन्द्रे च सा पद्मेषु च शोभनां सर्वशक्तिस्वरूपाया श्रीकृष्णे परमात्मनि यया च शक्तिमानात्मा यया च शक्तिमज्जगतो यया विना जगत्सर्वं जीवन्मृतमिव स्थितः या च संसारवृक्षस्य बीजरूपा सनातनी स्थितिरूपा वृद्धिरूपा फलरूपा च नारद श्रुत्पिपासा दया रूपा निद्रा नद्रा क्षमामतिः शान्तिलज्जा तुष्टिपुष्टि भ्रान्तिगात्यादिरूपिणी सा च संस्तुत्य सर्वेषां ततुरसमुवासः रत्नसिंहासनतस्यै प्रददौ राधिकेश्वरः एतस्मिन्नन्तरे तत्र सस्त्री कश्च चतुर्मुखः पद्मनाभैर्नाभि पद्मान् निःससार महामुने कमण्डलोधरश्रमा श्रीमांस्तपस्वी ज्ञानिनावरः चतुर्मुखैस्तं तुष्टाव प्रज्वलन् ब्रह्मतेजसा सा तदा सुन्दरी दृढा शतचन्द्रसमप्रभा वन्दशुद्धां सुगाधाना रत्नभूषणभूषणा रत्नसिंहासने रम्ये संस्तूय सर्वकारणम् उवास स्वामिना सार्धं कृष्णस्य पुरतो मुदा एतस्मिन्नन्तरे कृष्णोद्विधा रूपो बभूव सः वामार्धाङ्गो महादेवो दक्षिणे गोपिकापतिः दक्षिणे शुद्धस्फटिकसङ्काशः शुद्धस्फटिकसङ्काश कोशतकोटिर्विप्रभा त्रिशूलपट्टिशधरो व्याघ्रचर्माम्बरो हरः तप्तकाञ्चनवर्णाभो जटा भारधरः परः भस्मभूषितगात्रश्च सस्मितश्चन्द्रशेखरः दिगम्बरो नीलकण्ठः सर्पभूषणभूषिता बिभ्रद्दक्षिणस्तेन रत्नमालां सुसंस्कृताम् प्रपञ्च पञ्चवक्त्रेण ब्रह्मज्योतिः सत्यस्वरूपं श्रीकृष्णं परमात्मानमीश्वर कारणं कारणाञ्च सर्वमङ्गलमङ्गलं जन्ममृत्युजराव्याधिशोकभीतिहरं परः संस्तोय मृत्योर्मृत्युञ्चं यतो मृत्युञ्जयापितः रत्नसंवादने रम्ये समुवासरे पुरः श्रीमद्देवी भागवते नवमस्कन्धे द्वितीयोऽध्यायः जय जगदम्ब उदयोस्तु वै ह्रीं क्लीं जं दैवचे श्रीनारायण च अथ डिम्बोजले तिष्ठन्यावद्वै ब्रह्मणो वयः ततः स काले सहसा द्विधाभूतो बभूवः तन्मध्ये शुचरेकश्च शतकोटिप्रभः क्षणमरूयमाण च सन्नान्दपीडितः क्षुधा पित्रा मात्रा परित्यक्तो जलमध्ये निराशया ब्रह्माण्डसङ्ख्यनाथो यो दशर्षोर्ध्वमनाथवतो स्थूलतमप्सोऽपि नाम्ना देवो महाविराट परमाणुर्यथा सूक्ष्मात् परस्थूलात् तथाभ्यसौ तेजदा षोडशांशोऽयं कृष्णस्य परमात्मना आधारः सर्वविश्वानां महाविष्णुस्य प्राकृतः प्रत्येकलोमकूपेषु विश्वान् निखिलानि च अस्यापि तेषां सङ्ख्याञ्च कृष्णो वक्तुं न हि क्षमः अस्यापि तेषां सङ्ख्याञ्च कृष्णो वक्तुं न हि क्षमः सङ्ख्यां चेद्रजसामस्ते विश्वानां न कदाचन कदा क्षमः कदाचन ब्रह्मविष्णुशिवादीनां तथा संख्या न विद्यते प्रतिविश्वेषु सन्देवं ब्रह्मविष्णुशिवादया पातालात् ब्रह्मलोकान्तं ब्रह्माण्डं परिकीर्तितं तत ऊर्ध्वं च वैकुण्ठो ब्रह्माण्डात् बहिरेवतां तत ऊर्ध्वं च गोलोकः 50,000,000,000 नित्यसत्यस्वरूपश्च यथा कृष्णस्तथाभ्यं सप्तद्वीपस्मिता पृथिवी सप्तसागरसंयुता ऊनपञ्चाशदुपद्वीपा सङ्ख्यशैलवनानिदा ऊनपञ्चाशदुपद्वीपा सङ्ख्य ऊर्ध्वं सप्त स्वर्गलोका ब्रह्मलोकसमन्विताः ॐ पातालानि सप्तार्धश्च अक्रमवाद भूया ऊनपञ्चाशदुपद्वीपा सङ्ख्यशैलवनान्विता ऊनपञ्चाशदुपद्वीपा संख्यशैलवनान्विता पण एक अक्षर जास्त आहे 1 2 ऊनपञ्चाशदुपद्वीपा ऊनपञ्चाशदुपद्वीपा सङ्ख्यशैलवनान्विता ऊर्ध्वं सप्त स्वर्गलोका ब्रह्मलोकसमन्विताः पातालानि सप्तादश्चैवं ब्रह्माण्डमेव च ऊर्ध्वं धराया भूर्लोको भूर्लोकस्ततः परम् ततः परश्च सर्वलोको जनलोकस्तथा परः ततः परस्तपोलोकः सत्यलोकस्ततः परः ततः परं ब्रह्मलोकस्तप्तकाञ्चनसन्निभः एवं सर्वं कृत्रिमञ्च बाह्याभ्यन्तरमेव तद्विनाशे विनाशश्च सर्वेषामेव नारदो जलबुद्बुदवत् सर्वं विश्वसङ्गमनित्यकम् नित्यौ गोलोकवैकुण्ठो प्रोक्तौ शश्वतकृत्रिमो प्रत्येकं लोमकूपेषु ब्रह्माण्डं परिनिश्चितम् येषां सङ्ख्यां न जानाति कृष्णोऽन्यस्यापि का कथा प्रत्येकं प्रति ब्रह्माण्डं ब्रह्मविष्णुशिवादयः तिस्रः कोट्यसुराणां च संख्या सर्वत्र पुत्रको दिगीशाश्चैव दिक्पाला नक्षत्राणि ग्रहादयः भुवि वर्णाश्च चत्वारोऽप्यधो नागाश्चराचराः अधकालेऽत्र स विराडोर्ध्वं दृष्ट्वा पुनः पुनः चिड्डिम्बान्तरे च शून्यं च न द्वितीयं च किञ्चन चिन्तामवावशुद्युत्तोरुरोध च पुनः पुनः ज्ञानं प्राप्य तदा दध्यौ कृष्णं परमपूर्णं ततो ददर्श तत्रैव ब्रह्मज्योतिः सनातनम् नवीनजलदशां द्विभुजं पीतवादनं सस्मितं मुरली
मुरलीहस्तं भक्तानुग्रहकातरा तस्स्मितं मुरलीहस्तं भक्तानुग्रहकातरा जहाँ स बालकः सृष्टो दृष्ट्वा जगज्जनकमीश्वरं वरं कदा ददौ तस्मै वरेण समयोचितं वरेशः समयोजितं मत्समोन्नायुक्तश्च क्षुत्पिपासादिवर्णितः ब्रह्माण्डासङ्ख्यनिलयो भवस्वत्सवनया विधिवति निष्कामो निर्भयश्चैव सर्वेषां वरदो भव जन्म मृत्युरोगशोकपीडादिवर्जितो भव जन्म आहे का जरा मृत्यू इत्युक्त्वा दशकर्णे स महामंत्रं षडक्षरं दिक्कृत्वश्च प्रजापो वेदाङ्गप्रपरम्परां नाही बरोबर म्हणा बरोबर प्रणवादि चतुर्थ्यन्तं कृष्ण इत्यक्षरद्वयं वह्निजायान्तमिष्टञ्च सर्वविघ्नहरं परं काय म्हणले इथे प्रणवादि चतुर्थ्यन्तं कृष्ण इत्यक्षर कृष्ण का कृष्ण कृष्ण इत्यक्षरद्वयं त्यांना काय होतं वह्निजायान्तमिष्टञ्च सर्वविघ्नहरं परं चालू मंत्रं दत्त्वा तदाहारं कल्पयामास वै विभूषो यतां तद्ब्रह्मपुत्रो निबोधकथयामि ते प्रतिविश्वं यन्नैवेद्यं ददाति वैष्णवो जनः तत्षोडशांशो विषेणो विष्णोः पञ्चदशास्य वै निर्गुणस्यात्मनश्चैव परिपूर्णतमस्य च नैवेद्ये चैव कृष्णस्य न हि किञ्चित् प्रयोजनं यद्यद्ददाति नैवेद्यं तस्मै देवाय योजनः स च खादति तत्सर्वं लक्ष्मीनाथो विराट् तथा तञ्जमन्त्रवरं दत्त्वा तमुवाच पुनर्विभुवरमन्यं च विड्डन्ते तन्मे ब्रूहि ददामि च कृष्णस्य वचनं श्रुत्वा तमुवाच विराट् विभुः कृष्णं तं बालकस्तावद्वचनं समयोचितं बालकोवाच वरो मे त्वद्वदाम्बोजे भक्तिर्भवति निर्जलासरतं यावदायुर्मे क्षणं वा सुचिरं जपा त्वद्भक्तियुक्तलोकेऽस्मिन् जीवन्मुक्तश्च सन्ततं त्वद्भक्तिहीनो मूर्खश्च जीवन्न विमृतो हि सः नारायणस्यं जपेन तपसा यज्ञेन पूजनेन च व्रतेन च उपवासेन पुण्येन तीर्थसेवया कृष्णभक्तिहीनस्य मूर्खस्य जीवनं वृथा येनात्मना जीवितश्च तमेव न हि मन्यते यावदात्मा शरीरते तावत् शक्तिनिता पश्चाद्यान्तिगते तस्मिन् स्वतन्त्रा सर्वशक्तयः स च त्वञ्च महाभाग सर्वात्मा प्रकृते पुरः स्वेच्छामयश्च सर्वाद्यो ब्रह्मज्योतिसनातनः इत्युक्त्वा बालकसदरभिररामच नारद उवाच कृष्णप्रत्यक्षं मधुरां श्रुतिसुन्दरी श्रीकृष्णवाच सुचिरां सुष्टरां स्वस्थिरं तिष्ठ यथा हन्तवान् तथा भव ब्रह्मणो संख्यपाते च पातस्ते न भविष्यति अंशेन प्रतिबन्धाण्डे ब्रह्माण्डे त्वञ्चक्षुद्रविराट् भव त्वन्नाभिपद्मात् ब्रह्मा च विश्वद्रष्टा भविष्यति ललाटे ब्रह्मणश्चैव रुद्राश्चैकादशैवते शिवांशेन भविष्यन्ति सृष्टिहं संवरणाय च कालाग्निरुद्रस्वेष्वेको विश्वसंहारकाय कारकः पाता विष्णुश्च विषये रुद्रांशेन भविष्यति मद्भक्तियुक्तसततं भविष्यसि वरेण मे ध्यानेन कमनीयं मां नित्यं द्रक्ष्यसि निश्चितं मातरं कमनीयाञ्च मम पक्षस्थलजतां यमि लोके तिष्ठवसेत्युक्त्वा सोऽन्तरधीयतो गत्वा स्वलोकं ब्रह्माणं शङ्करं समुवाचः त्वष्टारं स्रष्टुमीशं च संहर्तुं चैव तत्क्षणात् श्रीभगवानुवाच दृष्टिं द्रष्टुं गच्छवत्स नभिपदमोद्भवोद्भव महाविराट् लोमकूपे क्षुद्रस्य च विदेनृणो गच्छ वत्स महादेव ब्रह्मलाभालोद्भवो भव अंशेन च महाभाग स्वयं च सुचिरं तप इत्युक्त्वा जगदानाथो विरराम विदेशुतो जगाम ब्रह्मा तन्नत्वा शिवश्च विश्वशिवदायकः महाविराट् लोमकूपे महाविराट् लोमकूपे शूद्रस्य च विधेषणो गच्छ वत्स महादेव ब्रह्मलाभालोद्भवो भव अंशेन च महाभाग स्वयं च सुचिरं तप नास्ति एकपञ्चाशत् श्लोक एकपञ्चशो महाविराट् लोमकूपे ब्रह्माण्डगोलके जले बभूव च विराट् क्षुद्रो विराडंशेन साम्प्रतम् श्यामो युवापीतवासा शयानो जलतल्पके ईशद्दास प्रसन्नासो विश्वव्यापी जनार्दनः तन्नाभिकमले ब्रह्मा बभूव कमलोद्भवः सम्भूय पद्मदण्डे च बभ्राम युगलक्षकम् नान्दञ्जगामदण्डस्य पद्मनालस्य पद्मजानाभिजस्य पद्मस्य चिन्तामापपिता तव स्थानं पुनरागम्य दध्यौ कृष्णपदाम्बुजं ततो ददर्श क्षुद्रन्तं ध्यानेन दिव्यचक्षुषा शयानञ्जलतल्पे च ब्रह्माण्डगोलकाप्लुतो यल्लोमकूपरे ब्रह्माण्डन्तञ्चं नारायण यल्लोमकूपे ब्रह्माण्डन्तञ्च तत्परमेश्वर श्रीकृष्णं चापि गोलोकं गोपगोपी समन्वितं तं संस्तुयवरं प्राप तदसृष्टिं चकारः बभूवुर्ब्रह्मणपुत्रा मानसा सनकादया ततो रुद्रकलाश्चापि शिवसेकादश स्मृताः दश स्मृताः बभूव पाता विष्णुश्च क्षुद्रस्य वामवारुदः चतुर्भुजश्च भगवान् श्वेतद्वीपे स चावसतो क्षुद्रस्य नापि पद्मे च ब्रह्मा विश्वसनुजः स्वर्गं मर्त्यं च पातालं त्रिलोकीं सचराचरा एवं सर्वं लोमकूपे विश्वं प्रत्येकमेव च प्रतिविश्वे क्षुद्रविराट् ब्रह्मविष्णुशिवादयः इत्येवं कथितं ब्रह्मन् कृष्णसङ्कीर्तनं शुभं सुखदं मोक्षदं ब्रह्मन् किं भूय श्रोतुमिच्छति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रनाम संदे तृतीयोऽध्यायः जय जगदम्ब उदयोस्तु
ऐं ह्रीं क्लीं जं च नारदवाच श्रुतं सर्वं मया पूर्वं तत्प्रसादात् सुतोपमम् अधुना प्रकृतीनां च व्यस्तं वर्णे पूजतम् कस्या पूजा कृता केन कथं मर्ते प्रचारिता केन वा पूजिता का वा केन वा प्रसुता तासां स्तोत्रं च ध्यानं च प्रभावं चरितं शुभं काभिः केभ्यो वरदत्तस्तन्मे व्याख्यातुमर्हति श्रीनारायण उवाच गणेश दुर्गा राधा लक्ष्मी सरस्वती सावित्री प्रभृते पञ्चरामृता आसां पूजा प्रतिष्ठा च प्रभावः परमाद्भुतः सुधोपमं च चरितं सर्वमङ्गलकारणम् प्रकृत्यं शाकलाया च दासां च चरितं शुभं सर्वं वक्ष्यामि ते ब्रह्मन् सावधानो निशामय काली एव सुन्दरा गङ्गा षष्ठीमङ्गलचण्डिका तुलसी मन्दिष्टा निद्रा सुधा च दक्षिणा संक्षिप्तमासान्तरितं पुण्यं श्रुतिसुन्दरं जीवकर्म विभागं च तच्च वक्ष्यामि सुन्दरं दुर्गायाश्च राधाया विस्तीर्णं चरितं मद तत्पश्चात् प्रवक्ष्यामि तद्वत् पश्चात् प्रवक्ष्यामि संक्षेपक्रमतः शृणु आदौ सरस्वती पूजा श्रीकृष्णेन विधिनिमिता यत्प्रदादान् मनुजरेड्डो मूर्खो भवति पण्डितः आविर्भूता यथा देवी वक्त्रस्य कृष्णयोषितः येष कृष्णं कामेन कामुकी कामरूपिणी स च विज्ञानिर्भावं सर्वज्ञ सर्वमातरं दामुवाचयितं सत्यं परिणाके सुखावः श्रीकृष्णवाच भज नारायणं साधुदेव नौषं च चतुर्भुजं युवानं सुन्दरं सर्वगुणयुक्तं च मत्सरं कामन्यं कामिनीनां च दासां च कामपूरकं कोटिगन्धर्वलावण्यं लीलालङ्कृतमीश्वरः कान्ते कान्तजमां कृत्वा यदि स्थातुमेच्छति त्वत्तो बलवती राधा न भद्रन्ते भविष्यति यो यस्मात् बलवन् वापि ततोऽन्यं रक्षितुं क्रमः कथं परान् साधयति यदि स्वयनमीश्वरः सर्वशास्ताहं राधां बाधितुमक्षमः तेजतामत्समा सा च रूपेण च गुणेन च प्राणादिष्टा दुर्देवी सा प्राणान् त्यक्तुजङ्ग्राः क्षमः प्राणतोऽपि प्रियपुत्र केषां वा कश्चन त्वं भद्रे गच्छ वैकुण्ठं तव भद्रं भविष्यति पतिं त्वमीश्वरं कृत्वा मोदस्वचुरं सुखम् लोकमोहवामक्रोध मानहिंसा विपरीडिता तेजसा तत्समा लक्ष्मीरूपेण च गुणेन च तया सार्धं तव प्रीत्या शश्रुत्काल परयास्यति गौरवं च हरिस्तुल्यं करिष्यति द्वयोर्पि प्रतिविश्वेषु तां पूजां महतीं गौरवान्वितां माघशुक्लपञ्चम्यां विद्यारम्भे च सुन्दरी मानवा मनवो दिवा मुनी इन्द्राश्च मुमुक्षुवा बसवो योगिनः सिद्धा नागा गन्धर्वराक्षसा मधुवरेण करिष्यन्ति कल्पे कल्पे लया विधि भक्तियुक्ता च तद्वाय वै चोपचाराणि षोडश गणवशाक्तोक्तविधिना ध्यानेन स्तवनेन च दिजेन्द्रियास्संयता च घटे च पुस्तकेऽपि च कृतवासुवर्णकुटिकां गन्धचन्दनचर्चितां कवचन्ते ग्रहीष्यन्ति कण्ठे वा दक्षिणे भुजे पठिष्यन्ति च विद्वांसः पूजाकले च पूर्णे इत्युक्त्वा पूजयामास तान् देवीं सर्वपूजिताम् ततस्तत्पूजनं च गुरुर्ब्रह्म विष्णुशिवादयः अनन्तश्चापि धर्मश्च मुनीन्द्रासनकादयः सर्वे देवाश्च नृपाश्च मानवादया बभूव पूजा नित्यं सर्वलोकैः सरस्वती नारद उवाच पूजाविधानं कवचं ध्यानं चापि निरन्तरं पूजोपयुक्तं नैवेद्यं पुष्पं च चन्दनादिकं श्रोतुं कौतूहलं मम वर्तते हृदयेषाश्वात्किमिदं श्रुतिसुन्दरम् श्रीनारायण उवाच शृणु नारद वक्ष्यामि कर्मशाकोत्कपद्धतिं जगन्मातः सरस्वत्या पूजा विधिसमन्विता माघस्य शुक्लपञ्चम्यां विद्यारम्भदिनेऽपि च पूर्वेन्द्रियमयं कृत्वा तत्राहीनं स्नात्वा नित्यक्रिया कृत्वा घटं संस्थाप्य भक्तिरः स्वशाक्तोकविधानेन तान्त्रिकेण वा अथवा पुनः गणेशं पूर्वमभ्यर्च गणेशं पूर्वमपि च ततो भीष्टां प्रपूजयेत ध्यानेन वक्षमाणेन ध्यात्वा बाह्यगणे द्रोम ध्यात्वा पुनः षोडशोपचारेण पूजयेत् व्रती पूजयोपयुक्तं नैवेद्यं यच्च वेदनिरूपितं वक्ष्यामि सौम्य तत्किञ्चिद्यथाधीतं यथागमम नवनीतं दधि क्षीरं लाजांश्च तिललड्डुकम् इक्षुमिक्षरदं शुक्लो वर्णं भगवगुणं मधु स्वस्तिकं शर्करां शुक्लो धान्यस्त्याक्षरमक्षरम् अनेच्छं शुक्लधान्यस्य पृथकं शुल्कमोदकं घृतसन्दर्भसंयुक्तं विविशानं यथोदकम् पिष्टकं कृतसंयुतं पिष्टकं स्वस्तिकस्यापि पक्वरं वा फलस्य च परमान्नं च सकृतं मिष्टान्नं च सुधोपमं नारिकेलं तदुदकं कसेरो मूलप्रमार्दकं पक्वरं वा फलं चारु श्रीफलं बदरीफलं कालदेशोद्भवं चारु फलं शुक्लं च संस्कृतं सुगन्धं शुक्लपुष्पं च सुगन्धं शुक्लचन्दनं नवीनं शुक्लवस्त्रं च शङ्खं च सुन्दरं मुने माल्यं च शुक्लपुष्पाणां शुक्लहारं च भूषणं जादृशं च श्रुतौ ध्यानं प्रदस्सं सुन्दरं तन्निबोधमवग भ्रमभञ्जनकारणं सरस्वतीं शुक्लगुरुवर्णां सुस्मितां सुमनोहरां कोटिचन्द्रप्रभामुष्पपुष्टश्रीयुक्तविग्रहां मन्निशुद्धां सुगाधानां वीणापुस्तकधारिणीं रत्नसारेन्द्रनिर्माण नवभूषणभूषां सुपूर्णां सुरगणैर्ब्रह्मविष्णुशिवादिभिः वन्दे भक्त्या वन्दितां च मुदीन्द्रमनुमानवैः एवं ध्यात्वा च मूलेन सर्वं दत्त्वा विचक्षणः संस्तूय कवचं धृत्वा प्रणमेत् दण्डवद्भिः येषां चेयमिष्टदेवी तेषां नित्यक्रियां मुने विद्यारम्भे च परशान्ते सर्वेषां पञ्चमे दिने सर्वेपयुक्तं मूलं च वैदिकाष्टाक्षरः परः येषां येनोपदेशो वा तेषां समूल एव च
सरस्वती चतुर्थ्यन्तं वह्निजायान्तमेव च लक्ष्मीमायाधिकञ्चैव मन्त्रोऽयं कल्पपादपः पुरा नारायणश्चैमं वाल्मीकायर्वाणतिः प्रददौ जाह्नवीतीरे पुण्यक्षेत्रे च भारते भृगुर्ददौ च शुक्राय पुष्करे सूर्यपर्वणि चन्द्रपर्वणि मारीचो ददौ वाक्पतये मुदा वृको चैव ददौ दुड्डो ब्रह्मापदरिकाश्रमे आस्तिकस्य चरत्कारोर्ददौ क्षीरोदसन्निधौ विभाङ्गटो ददौ मेरी ऋष्यशृङ्गाय धीमते शिवकणादमुनये गौतमाय दहुना सूर्यश्च याज्ञवल्क्याय तथा कात्यायनाय शेषः पाणिने चैव भारद्वाजाय धीमते ददौ शाकटायनाय सुतले बलिसंसदि चतुर्लक्षजपेन्नैव मन्त्रसिद्धो भवेन्द्रणां यस्य स्याम् मन्त्रसिद्धो हि बृहस्पतितमो भवेत् कवचं शृणु विप्रेन्द्र यद्दत्तं ब्रह्मणा पुरा विश्वस्रष्टा विश्वजयं भृगवे गन्धमादने उवाच ब्रह्मणं ब्रह्मविदां श्रेष्ठो ब्रह्मज्ञानविचारदो सर्वज्ञ सर्वजनको सर्वेश सर्वपूजितो सरस्वस्त्याश्च कवचं ब्रूहि विश्वजयं प्रभो अजातयामं मन्त्राणां समूहसंयुधं परं नारायण ब्रह्मोवाच वत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिदारं श्रुतिसुखं सत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वैरासमण्डले अतीव गोपनीयं च कल्पवृक्षसमं परम् अश्रुता श्रुतमन्त्राणां समूहै च समन्वितः यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूर्णः यद्धृत्वा पठनात् ब्रह्मन् बुद्धिमांश्च बृहस्पतिः पठनात् धारणात् वाग्मी कवीन्द्रो वाल्मीको मुनिः स्वायम्भुवो मुनश्चैव यद्धृत्वा सर्वपूजितः कणादो गौतमः कण्वः पाणिनिः शकटायनः ग्रन्थञ्चकार यद्धृत्वा दक्षः कात्यायनः स्वयं वेदविभागं च पुराणान्यखिलानि च चकारलीलामात्रेण कृष्णद्वैपायनः स्वयं शातातपश्च धृत्वा वेदविभागं च पुराणान्यखिलानि च चकारलीलामात्रेण कृष्णद्वैपायनः स्वयं शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनात् ग्रन्थं याज्ञवल्क्यश्चरा चकारसः ऋषशृङ्गो वरद्वाच शास्त्रिको देवलस्तथा जैगीषव्यो ययाति च रद्वा सर्वत्र पूजितः कवचस्यास्तविप्रेन्द्र ऋषिरेव प्रजापतिः स्वयं छन्दश्च बृहती देवता शारदाम्बिका सर्वतत्त्वपरिज्ञानो सर्वार्थसाधनेषु च कविता सर्वासु विनियोगप्रकीर्तितः श्रीं ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वदा श्रीं वाग्देवदायै स्वाहा बालं मे सर्वदावतु ॐ ह्रीं सरस्वत्यै स्वाहेति श्रोत्रे पातु निरन्तरम् ॐ ह्रीं भगवत्यै सरस्वत्यै स्वाहा नेत्रयुग्मं सदावतु ॐ ऐं ह्रीं वाग्वादिने स्वाहा नमः मे सदावतु नसां मे सर्वदावतु ह्रीं विद्याधिष्ठातृदेव्यै स्वाहा चोष्टं सदावतु ॐ श्रीं ह्रीं ब्राह्मे स्वाहेति दन्तपङ्क्तिं सदावतु ऐमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु ॐ ऐं श्रीं ह्रीं पातु मे ग्रीवां स्कन्धौ मे श्रीं सदावतु ॐ ह्रीं विद्याधिष्ठातृदेव्यै स्वाहा वक्षः सदावतु ॐ ह्रीं विद्यादिस्वरूपायै स्वाहा मे पातु नाभिकाम् ॐ ह्रीं क्लीं वाण्यै स्वाहेति मम हस्तौ सदावतु ॐ सर्ववर्णात्मिकायै स्वाहा पादयुग्मं सदावतु ॐ वागधिष्ठातृदेव्यै स्वाहा सर्वं सदावतु ॐ सर्वगण्डवासिन्यै स्वाहा प्राच्यां सदावतु ॐ सर्वजिह्वाग्रवासिन्यै स्वाहाग्नि दिशि रक्षतु ॐ ऐं ह्रीं श्रीं क्लीं सरस्वत्यै बुधजनन्यै स्वाहा सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु ऐं ह्रीं श्रीं अक्षरो मन्त्रो नैऋत्यां सर्वदावतु ॐ ऐं जिह्वाग्रवासिन्यै स्वाहा मां वारुणोवतु ॐ त्रयोशतिः त्रिशीतिः ॐ सर्वाम्बिकायै स्वाहा वायव्ये मां सदावतु ॐ ऐं ह्रीं क्लीं गद्यवासिन्यै स्वाहा मामुत्तरेवतु ॐ ऐं सर्वजातरवासिन्यै स्वाहेशान्यां सदावतु ऐं ॐ ह्रीं सर्वपूजितायै स्वाहा चोर्त्वं सदावतु ॐ ह्रीं पुस्तकवासिन्यै स्वाहा धो मां सदावतु ॐ ग्रन्थबीजस्वरूपायै स्वाहा मां सर्वतोवतु इति ते कथितं विप्रो ब्रह्ममन्त्रौ कविग्रहं विदं विश्वजयन्नामो कवचं ब्रह्मरूपकम् पुराश्रुतं धर्मवक्त्रात् पौर्वते गन्धमादने तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्विधिवत्सरं वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवद्भूमौ कवचं धारयेत् पञ्चलक्षजपेनैव सिद्धिं तु कवचं भवेत्
यदि स्यात् सिद्धकवचो बृहस्पतिसमो भवेत् महावाग्मी कवीन्द्रश्च त्रैलोक्यविजयो भवेत् शक्नोति सर्वं जेतुं च कवचस्य प्रसारदा इदं च कण्वशाखोक्तं कवचं कथितं मुने स्तोत्रं पूजाविधानं च ध्यानं च मदनं शृणु ध्यानं च वदनं शृणु नारायण श्रीमद्देवी भागवते वर्णनं चतुर्थोऽध्यायः जय जगदम्ब उदयोस्तु।